सीतापति राम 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 राम। श्री रामनाम संकीर्तन की जय। श्रीमद् भागवत भगवान की जय। गोपिका जीवन स्मरण गोविंद गोविंद। जय जानकी कांत स्मरण। जय जय राम राम। हर नम पार्वती पदये हर महादेव। सिद्धि विनायक स्वामी की जय। आंजनेय स्वामी की जय। सद्गुरु महाराज की जय। सकल साधुमल्ली की जय। ஸ்ரீயப்பதியான சீதாராமனுடைய பூர்ண அனுகிரக விசேஷத்தினால் நடந்து வரக்கூடிய ஸ்ரீமத் பாகவத மகா யக்ஞத்தில் நேற்று 7வது ஸ்கந்தம் சரியாக வரல. அதனால் மறுபடியும் 7வது ஸ்கந்தத்தில் முதல் அத்தியாயத்திலேருந்து நம்ம பாராயணம் பண்ணலாம். ராம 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 ராம. ஓம் நமோ பகவதே வாசுதேவாய. श्रीमद् भागवतम सप्तम स्कंदम प्रथम अध्याय। ओम नमो भगवते वासुदेवाय। श्रीमद् भागवत महापुराणम सप्तम स्कंदः अथ प्रथमोऽध्यायः। राजोवाच समप्रिय सुहृद् ब्रह्मण्य भूतानां भगवान् स्वयं इन्द्रस्यात्य कथं दैत्यान् अवदित् विषमो यदा न ह्यस्यार्थः सुरगणैः साक्षात् निःश्रेयसात्मनः नैवासुरप्य वित्वेषो नोत्वेकश्चाहुणस्य हि इदनसु महाभाग नारायण गुणान् प्रति संशय सुमहान जातस्तद्भवश्चेत्तुमर्हति। श्री सुगोवाच साधुपृष्ठ महाराज हरे चरितम् अद्भुतं यद्भागवत माहात्म्यं भगवद्भक्तिवर्तनं गीयते परमं पुण्यं ऋषिभिर्नारदादिभिः दत्त्वा कृष्णाय मुनये कथयिष्ये हरिः कथां निर्गुणो अभिह्यजो अव्यक्तो भगवान् प्रकृते परः स्वमाया गुणमाविश्य बात्यपादकतां गतः सत्त्वं रजस्तम इति प्रकृते नात्मनो पुनः न तेषां युगपत्राजन् ह्रास उल्लास एव वा जयकालित्तु तत्सत्त्वस्य देवऋषिन् रजसो असुरान् तमसो यक्ष रक्षांसि तत्काल अनुगुणो अभजत् ज्योतिरादि इवाबादि संगतान्न विविच्यते विदन्त्यात्मानमात्मस्थं मदित्वा कवयो अन्धतः यदा शुश्रूषु पुर आत्मनः परो रजसुजत्येष पृथक् स्वमायया सत्त्वं विचित्रासु श्रीरंसुरेश्वरः सयिष्यमानस्तम येलयत्यसौ कालं चरन्तं सृजति स आश्रयं तदानुपुंजं नरदेव सत्यकृत् ययेष राजन्नपि काल ईशिदा सत्त्वं सुरानेकम् इवैदयत्यतः तत्प्रत्यनेकान् असुरान् सुरप्रियो रजस्तमस्कान् प्रणिमोत्युरश्रवः। अत्र उदाहृतः पूर्वम् इतिहासः सुरर्षिणा प्रीत्या महाक्रदो राजन् पृच्छ्यते अजातशत्रवे दृष्ट्वा महात्पुतं राजा राजसूये महाक्रदो वासुदेवे भगवति सायुज्यं चेति भूभुजः तत्रासीनं सुरऋषिं राजा पाण्डुसुतक्रदो पप्रच्छ विस्मितमना मुनीनां शृण्वतामिदं। श्री युधिष्ठिरोवाच अहो अद्यत्पदं ह्येतत् दुर्लभैकान्तिनामपि वासुदेवे परे तत्त्वे प्राप्तिश्चैत्यस्य दिर्विषः एतत् वेदितुमिच्छामः सर्व एव वयं मुने भगवन्निन्तया वेणो त्वजैस्तमसि पादितः तमघोषसुतवेणो त्वजैस्तमसि पादितः तमघोषसुतपाव आरप्य कलभाषणात् सम्प्रत्यमर्षि गोविन्ते तन्दवक्त्रस्य दुर्मतिः सबदो असकृत् विष्णुं यद्ब्रह्म परम अव्ययं चित्रण जादो जिह्वायां नान्तं विविशदुस्तमः पदं तस्मिन् भगवति दुरवक्राः दामणि पश्यतं सर्वलोकानां लयमीय दुरञ्जसा एतद् भ्राम्यति मे बुद्धिर् दीपाच्चित् इव वायुना। बृह्येतत् अद्भुततमं भगवान् तत्र कारणं। श्री सुवाच श्रीसुगोवाच राज्ञस्तत्पच आकर्ण्य नारदो भगवान् ऋषिः दुष्टप्राह समाभाष्य शृण्वत्यास्तत्सद कदाः। नारदोवाच निन्दनस्तव सत्कारान् यक्कारत्तं कलेवरं
प्रधानपरयो राजन् अविवेकेन कल्पितं हिंसा तद अभिमानेन दण्डपारुष्ययोर् यदा वैषम्यमिह भूतानां ममाहमिति पार्थिव यन्निवर्त अभिमानो अयं तत्पदार्थ प्राणिनां वतः तदन्नस्य कैवल्यात् अभिमानो अखिलात्मनः परस्य तपकर्तुर्हि हिंसो केनास्य कल्प्यते तस्मात् वैराणपन्थेन निर्वैरेण भयेन वा स्नेहात् कामेन वा युञ्चात् कदञ्चित् नेक्षते पृथक् यदा वैराणपन्थेन मध्यस्थन्मयदामियत् न तदा भक्तियोगेन इति मे निश्चिता मतिः कीटभेषस्कृता वृत्तः कुट्यायां तमनुस्मरन् संरम्भभययोगेन विन्तते तत्स्वरूपताम् एवं कृष्णे भगवति माया मनुज ईश्वरे वैरेण भूतपाप्मानस्तमापुर् अनुचिन्तया कामात् द्वेषात् भयात् स्नेहात् यदा भक्त्यैश्वरे मनः आवेश्य तदकं हित्वा बहवस्तद्गतिं गताः गोप्य कामात् भयात् कंसो द्वेषात् चैत्यादयो नृपः सम्बन्धात् कृष्णया स्नेहात् योऽयं भक्त्या वयं विभो कथमो अभिनवेणः स्यात् पञ्चानां पुरुषं प्रति तस्मात् केनाप्युपायेन मनकृष्णे निवेशयेत् मातृससेय वैचित्यो कन्दवक्रश्च पाण्डव पार्षदप्रवरौ विष्णोर् विप्रसापात् पदाच्युतौ युधिष्ठिरोवाच कीदृश कस्य वा शापो हरिदास अभिमर्शनः हर्षतेय इवाबाधि हरेरेकान्तिनां भवः देहेन्द्रियासुहीनानां वैकुण्ठपुरवासिनां देहसम्बद्धसम्बद्धम् एतदाख्यातुम् अर्हसि तदुवाच एकदा ब्रह्मणा पुत्र विष्णोर्लोकं यदृच्छयां सनन्तनादयो जग्मुश्चरन्तो भुवनत्रयं पञ्चषट्टायना अर्बावाः पूर्वेषामपि पूर्वजः दिक्पासदा शिशुन् मत्वा स्वास्थौ तान् प्रत्यषेधताम् आशपन्नकुपिता एवं युवां वासं न च ततः रजस्तमप्यां रहिते पादमूले मदत्विषः पाविष्टाम् आसुरीं योनिं बालिशो यादमास्पदः एवं शब्दौ स्वभवनात् पदन्तौ तैः कृपालुभिः प्रोक्तौ पुनर्जन्माभिर्वा त्रिभिर्लोकाय कल्पतां त्यक्त्यादे तौ तिदेः पुत्रौ दैत्यदानववन्तितौ हिरण्यकशिपुर्ज्येष्ठो हिरण्याक्षो अनुजस्ततः अदो हिरण्यकशिपुर्हरिणा सिंहरूपिणा हिरण्याक्षो दरोत्तारे विप्रदा सौकरं बभुः हिरण्यकशिपो पुत्रं प्रह्लादं केशवप्रियं जिगांसुरहरोन्नानां यातना मृत्युहेदवे सर्वभूतात्मभूतं तं प्रशान्तं समदर्शनम भगवद्देजसा स्पृष्टं नाशक्नोत हन्तुमुद्यमैः अधस्थो राक्षसौ जादो केशिन्यां विश्रवस्सुतौ रावणकुम्भकर्णश्च सर्वलोकोपदापणौ तत्रापि राघवो भूत्वा न्यहणच्छापम् उक्तये रामवीर्यं श्रोष्यसि त्वं मार्गण्डेय मुखात् प्रभो दावेव क्षत्रियो जादौ मातृस्वस्रात्मजौ दव अधुना शापनिर्मुक्तौ कृष्णचक्रहदामहसौ वैराणुबन्धतीव्रेण ध्यानेन अच्युतसात्मदां नीदौ पुनर्हरेः पार्श्वं जग्पदर्विष्णुपार्षदौ युधिष्ठिरोवाच विद्वेषदैरे पुत्रे कथमासीन् महात्मनि ब्रूहि मे भगवान् येन प्रह्लादस्य अच्युतात्मदा इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे प्रह्लादचरितो उपक्रमे प्रथमोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिकाजीवनस्मरणं गोविन्द गोविन्द। अथ द्वितीयोऽध्यायः। तदुवाच प्रातर्येवं विनिहते हरिणा क्रोडमूर्तिना हिरण्यकशिपुराजन् पर्यतप्यतृषा शुचा आहचेतं वृषाक्रोधः सन्दष्टस्तशनच्छतः कोपज्वलप्यं चक्षुर्भ्यां निरीक्षण धूम्रमम्बरं करादंशक्रुदृष्ट्या दुष्प्रेक्ष्य प्रगुडिमुखः शूलमुत्यम्य हतसि दानवान् इदमब्रवीत् भो भो दानवदैत्येया त्रिमूर्तत्रयक्षशम्बर सदबाहो हयग्रीव नमुच पाक इल्वल विप्रसिद्धे मम वचः कुलोमन्न शकुनादयः शृणुता अनन्तरं सर्वे प्रियदामाशुमाचिरं सपत्तिर्गाधः श्रुत्रे प्रादामे दैतत् सुहृत् पाष्टिग्रहेण हरिणा समेनाप्युपदापणिः तस्यः त्यक्तस्वभावस्य तृणर्मायावणौकसः भजन्त भजमानस्य बालस्यैव अस्थिरात्मनः मच्चूलभिन्नग्रीवस्य भूरिणा रुद्रेण वै रुद्रप्रियं दर्पयिष्ये भ्रातरं मे गतव्यतः तस्मिन् कूले अहिते नष्टे वृत्तमूले वनस्पतौ विडवा इव शुष्यन्ते विष्णुप्राणादिवौकसः तावत्यादभुवं यूयं विप्रक्षत्रसमेदितां सूदयत्वं नवो यक्ष स्वाध्याय व्रतदानिन कृष्णत्वच क्रियामूलो यज्ञो धर्ममय पुमान् देवर्षि पितृबोधानां धर्मस्य च परायणं यत्र यत्र त्वजा गावो वेदा वर्णाश्रवाक्रियः तं तं जनपदं याद सन्दीपयद दृश्यत इति ते भर्तृनिर्देशम् आदाय शिरसा आतृता तदा प्रधानं कथनं विदुः कथनप्रियाः पुरप्राम वृजोद्यान क्षेत्र राम आश्रमाघरान् केडगर्भणघोषांश्च तदुः पत्तनानि च
केचित् कनित्र विविदुः सेदुप्राकार गोपुरान् आजीव्यांश चिच्युतवृक्षान् केचित् परशुबाणयः प्रादहन् शरणान्यन्य प्रजानां ज्वलितोन्मुखैः एवं वृत्रकृते लोके दैत्येन्द्र अनुचरैर्मुहुः दिवं देवः परित्यज्य भुवि चेरुरलक्षिताः हिरण्यकशिपुर्प्रादुः संवरे तस्य दुःखितः कृत्वा कडोदकादीनि प्रातृपुत्रान् असान्त्वयत् शकुनिं संवरं दृष्टं भूतसन्तापनं मृगं पालनामं महानामं हरिश्मश्रु मदोत्कचं तन्मातरं वृषाबाणं तिथिं च जननीं गिरा लक्ष्मया देशकालज्ञ इदमाह जनेश्वर हिरण्यकशिपुर्वाच अम्बाम्ब हे वधूपुत्र वीरं मा अर्हत चोचितं विभोर् अभिमुखे श्लाघ्यः सूराणां वध ईप्सितः भूतानामिह संवासः प्रभायामिव सुव्रते दैवे नैकत्र निदानम् उन्निदानं स्वकर्मभिः नित्य आत्मा अव्ययः स्वतः सर्वक सर्ववित्परः तत्ते असौ आत्मनो लिङ्गं मायया विसृजन् गुणान् यदाम्बसा प्रचलदा तरव अविचला इव चक्षुषा भ्राम्यमाणेन दृश्यते चलति बभूः एवं गुणे भ्राम्यमाणे मनश्चविकल्पमान् यादि तत्साम्यतां पत्रे ह्यलिङ्गो लिङ्गवाणिव एष आत्मविपर्यासो ह्यलिङ्गे लिङ्गभावना एष प्रियप्रिययोगो वियोगः कर्मसंस्कृतिः सम्भवश्च विनाशश्च शोकश्च विविधस्मृतः अविवेकश्च चिन्ता च विवेकस्मृतिरेव च अत्राप्य उदाहरणम् इमम् इतिहासं पुरातनं यमस्य प्रेतबन्धूनां संवादं तं निबोधत उसी नरेश बाबुत्राज सुयक्ते इति विश्रुतः सपत्ननिहतो युद्धे ज्ञातय तम् उपासत विसिन्नरत्नकवचं विपृष्ट आवरणसृजं सरनिर्भिन्न हृदयं शयानम् अश्रुकाबिलं प्रकीर्णकेशं तस्ताक्षं रभसा दष्टदच्छदं तच कुण्डमुखाम्बोजं छिन्नायुधभुजं मृदे उषि नरेन्द्र विधिना तदा कृतम परिमहेश्य सम प्रसमेक्ष्य दुःखिताः अतस्मनादेति करेरुरो पृशं तन्त्यं मुखस्तत् पदयोर्पापदन् तदच्च उच्चै तैताङ्घ्रिपङ्कजं सिञ्चिन्त्य अश्रहे कुशकुङ्कुमारुणैः प्रशस्तकेशाभरणः शुचं नृणां सुजत्यः आक्रन्दनया बिले अहो विधात्रा आघरणेन न प्रभो भवान् प्रणीतो तृग् अगोचरां द्रसाम् उसी नराणाम् असि प्रत्यतः पुरा हृदो अधुना येन शुचं विवर्तनः वया कृतज्ञेन वयं महीपदे कथं विनाश्याम सुहृत्तमेन ते तत्राणयाणं दववीरभातयोः शुश्रूषदीनां दिश यत्र यास्यसि एवं विलपदीनां वै परिगृह्य मृतं पदिम् अनिच्छदीनां निर्धारम् अर्को अस्तम संयवर्तत तत्र प्रेतबन्धूनाम् आश्रित्य परिदेवितम् आहदान बालको भूत्वा यम स्वयम् उपागतः यमोवाच अहो अमीषां वयसाधिकानां विपश्यतां लोकविधिं विमोहः यत्र गतस्तत्र गतं मनुष्यं स्वयं सधर्म अभिशोचन्त्यपार्थम् अहो वयं धन्यतमा यतत्र त्यक्ता कुतृभ्यं न विचिन्तयामः अवक्ष्यमाण अबलभृगादिभिः स रक्षिता रक्षति यो हि गर्भे य इच्छेसः सुनिधीदम् अव्ययो य एव रक्षत्यबलं पदे चयः तस्याबलः क्रीडनमाहुरीषितुः चराचरं निग्रहसङ्ग्रहे प्रभुः पदिच्युतं तिष्ठति दिष्टरक्षितं गृहे स्थितं तत्विहतं विनश्यति जीवत्यनादो अभि तदीक्षतो वने गृहे अभिगुप्त अस्य हदो न जीवति भूतानि दैस्ते रजयोनि कर्मभिर्भवन्ति काले न भवन्ति सर्वशः तत्र हात्वा प्रकृतावपि स्थितस्तस्यः गुणैरन्यतमो निपत्यते इदं शरीरं पुरुषस्य मोहजं यदा पृथक् भौतिकमीयते गृहं यदोदकैः पार्थिवदैजसैन्द्रजन कालेन जातविकृत विनश्यति यदा नलो तारस्य भिन्न ईयते यदा निलो देहगत पृथक् स्थितः यदा नभस्वर्गतं न सज्जते तदा पुमान् सर्वगुणाश्रयपरः सुयज्ञान्वयं छेदे मूढात् यमनु शोचते यश्रोता यो अणुभक्तेः स न दृश्यते कस्यचित् न श्रोताननुभक्ताय मुख्य अप्यत्र महानसुः यस्त्रिहेन्द्रियवाणात्मा स चान्यः प्राणदेहयोः भूतेन्द्रियमनोलिङ्गान् देहान् उच्चावचान् विभुः
वजतु सृजति ह्यं यस्तच्चापि स्वेन तेजसा यावल्लिङ्गान् विदोह्यात्वा तावत् कर्मनिबन्धनं यावल्लिङ्गान् विदोह्यात्मा तावत् कर्मनिबन्धनं ततो विपर्यः क्लेशो मायायोग अनुवर्तते विदता अभिनिवेशो अयं यद्गुणेष्वर्थः अर्थदृक्वचः यदा मनुरः स्पर्तः सर्वमैन्द्रियं वृषा अदनित्यम् अनित्यं वा नेह शोचन्ति तत्विदः नान्यथा शक्यते कर्तुं स्वभाव शोचतामिति लुप्तको विभिने कश्चित् पक्षिनाम निर्मितो अन्धकः विदत्य जालं विदते तत्र तत्र प्रलोभयन् पुलिङ्गमिदनं तत्र विचरत् समदृश्यते तयो कुलिङ्गे सहसा लब्धगेडु प्रलोभिता सा सज्जत चचस्तन्त्यां महिषी कालयन्त्रितां कुलिङ्गस्तां तथा आवण्णां निरीक्षः पृषतिकिरः स्नेहात् अकल्पकृपणः पद्यदेव यत् अहो अकरुणो देवः स्त्रिया आकरुणया विभुः कृपणं मानसोचन्त्या दीनया किं करिष्यति कामो नयद मां देवः किमत्तेनात्मनो हि मे दीनेन जीवदा दुःखमणेन विदुरायुषा कथं त्वचादपक्षांस्तान् मातृहीनान् विवर्ण्यहं मन्दवाक्यः प्रतीक्षन्ते नीडे मे मातरं प्रजाः एवं कुलिङ्गं विलपन्तमारात् प्रिया वियोगादुरम् अश्रुकण्ठं स एवदं साकुणिकः शरेण विव्याधकालप्रहितो विलीनः एवं योऽयम् अपश्यन्त्य आत्मापायम् अबुद्धयः नयनं प्राप्स्यत शोचन्त्यः पदिं वर्षसदैरवि हिरण्यकशिपुरुवाच बाल एवं प्रवदति सर्वे विस्मितचेतसः ज्ञादयो मेनिर सर्वम् अनित्यम् अयदोत्थितं यम एतदुपाख्याय तत्रैव अन्तर्दीयते ज्ञादयो अभिश्रियज्ञस्य चक्रु यत् साम्प्रदायिकम् अथ शोचत मा योऽयं परं चात्मानम् एव च क आत्मा क परो पात्र स्वीय पारक्य एव वा स्वपरा अभिनिवेशेन विज्ञानेन देहिनाम् स्वपरा अभिनिवेशेन विना अज्ञानेन देहिनां नाद्वाच इति तस्य पदोर्वाक्यं स्थितिराहर्ण्य सष्णुषा पुत्रशोकं क्षणात् त्यक्त्वा तत्त्वे चित्तम् अधारयत् श्रीमद्भागवते महापुराणे मारवंशं संहितायां सप्तमस्कन्धे शोकापनयनं नाम तृतीयोऽध्यायः श्री हरे नमः श्री हरे नमः श्री हरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द अथ तृतीयोऽध्यायः अद्वाच हिरण्यकशिपो राजन् अजयम् अजरामरम् आत्मानम् अप्रतित्वन्तं एकराजं व्यदित्सद सदेवे मन्दरत्वन्यां तपः परमदारुणम् ओत्पबाहुर्नभो दृष्टिः पादाङ्कुष्ठाश्रितावनिः जडादिदिभिः रेजे सांवर्तक इवांशुभिः तस्मिन् तपस्तप्यमाने देवः स्थानानि बेजरे तस्य मत्तः समुद्बोधः सदोम अग्निस्तवोमयः निर्जगोत्वम् अधोलोह नद अदपत् विश्वगीरितः चक्षुपुर्नत्युतन्वन्तः सत्पिबात्रिश्चचालभूः निवेदसक्रहास्दारा जज्वलश्च दिशोदश तेन तप्ता दिवं त्यक्त्वा ब्रह्मलोकं ययुस्वरः तत्र विज्ञापयामासुर्देवदेव जगत्पदे दैत्येन्द्रतपसा तप्ता दिवि स्थातुं न शक्नुमः अस्य चोपशमं गोमण्ड विदेहि यदि मन्यसे लोकान् यावन् नङ्क्षन्ति बलिहारास्दवा विभुः तस्यायं किल सङ्कल्पश्चरदो दुश्चरं तपः श्रूयतां किं न विदितः दवादाभि निवेदितः सृष्ट्वा चराचरमिदं दवोयोगसमाधिना अत्यास्ते सर्वदिष्ट्येभ्यः परमेष्टि निजासनं तदहं वर्तमानेन दवोयोगसमाधिना कालात् पुनश्च नित्यत्वात् साधयिष्ये तदात्मनः अन्यदेदं विदास्ये अहम यदा पूर्वं ओजसा किमन्यहे कालनिर्दोधे कल्पान्ते वैष्णवादिभिः इति शुश्रमनिर्बन्धं तप परममास्थितः विदत्त स्वानन्तरं युक्तं स्वयं त्रिभुवनेश्वर तपासनम त्रिजकपाम पारमेष्ट्यं जगत्पदे पवाय श्रेयसे बुद्ध्यै क्षेमाय विजयाय च इति विज्ञापितो देवैर् भगवान् आत्मबोध्रुव परिदो कृगुदक्षात्यै ययो दैत्यस्वराश्रमं न ततश्च प्रतिच्छन्नं वल्मीकतृणकीचकैः पिपीलिकाभिर् आचिर्णम् एतस्तं मांसशोणितं तपन्तं तपसा लोकान् यदा प्रापहितं रविं विलक्ष्य विस्मितप्राह प्रहसन् हंसवाहनः ब्रह्मोवाच उत्तिष्ठ उत्तिष्ठ पत्रं ते तपसित्वा असि काश्यप परदो अहम् अनुप्राप्तो
प्रियतां यत्सुतो वरः अत्राक्षम् अहम् एतत्ते तत्सारं महदद्भुतं कंसपक्षितदेहस्य प्राणाहि अस्तिषु शेरते एतत्पूर्वशयश्चक्रुर्न करिष्यन्ति चापरे निरम्बुर्धारयत् प्राणान् को वै दिव्यसमासदं व्यवसायेन दे अनेन दुष्करेण मनस्विनां तपोनिष्ठेन भवता जिदो अहमतिदिनन्तन ततस्त आशिष सर्वा तदाम्य असुरपुङ्गव प्राप्त्यस्य ते अवर्त्यस्य दर्शनं नाफलं मम नादवाच इत्युक्त्वा आदिभवो देव भक्षिताङ्गं पिपीलिकैः कमण्डल जलेन औक्षत् दिव्येन अमोघराधसा सतत केशक वल्मीघात् सकवोज बलान्वितः सर्व अवयव संपन्नो वज्र संहरणो युव उत्थितस्तप्त हेमावो विभावसुरिवैदसः स निरीक्षाम्बरे देवं हंसवाहम् अवस्थितं ननाम शिरसा भूमौ तत्तत्सन महोत्सवः उत्थाय प्राञ्जलिः ब्रह्म ईक्षमाणो तृषा विभुम् हर्षाश्रु पुलकोद्वेदो गिरा गत्कतया गृणात् हिरण्यकशिपुरुवाच अल्पान्ते कालसृष्टेन यो अन्तेन तमसा आवृतम् अभिव्यनत् जगदिदं स्वयं ज्योतिः स्वरोचिषा आत्मना त्रिवृद्धा चेदं सुजत्यवधि लुम्पदे रजसत्त्वतमो दाम्ने पराय महदे नमः आद्याय बीजाय ज्ञानविज्ञानमूर्तये प्राणन्त्रिय मनोबुद्धि विकारेर्व्यक्तिबीषे त्वं ईशिषे जगतस्तस्तुषश्च प्राणेन मुख्येन पदि प्रजानां चित्तस्य चित्तिर्मण इन्द्रियाणां पदिर्महान् गुणभूतगुणाशयेश त्वं सप्ततन्तून् विदनोषि तन्वा त्रय्या साधुहोत्रकविद्यया च त्वमेक आत्मवदाम् अनादिरनन्तपारः कविरन्तरात्मा त्वमेव कालः अनिमिषो जनानाम् आयुर्लवात्या अवयवः क्षिणोषि कूटस्थ आत्मा परमेष्ट्यजो महंस्त्वं जीवलोकस्य जीव आत्मा तत्परम नापरम् अप्यनेजत् देजश्च किञ्चित् व्यतिरिक्तमस्ति विद्याकलास्ते धनवश्च धर्मः हिरण्यगर्भो असि बृहत्त्रिपुष्टः रक्तं विभो स्थूलमिदं शरीरं येनेत्य प्राणमनोगुणं स्त्वं वंशे स्थितो दामणि पारमेष्ट्य अव्यक्त आत्मा पुरुषः पुराणः अनन्ताव्यक्तरूपेण येनेदम् अखिलं तदम् चिदं चिच्चक्तियुक्तस्य तस्मै भगवते नमः यदि तस्य अभिमदान् वरान्मे वरदोत्तम बोधत्यस्तत् विसृष्ट्यप्य मृत्युर्मा मून् मम प्रभो नान्तर्बहिर्दिव रक्तम् अन्यस्मादपि चायुधैः न भूमोर्नाम्बरे मृत्युर्न नरैर्न मृगैरपि यशुभिर्वा वा असुमद्भिर्वा सुरासुरमहोरगैः अप्रति त्वं त्वदां युक्ते एकपत्यं च देहिनां सर्वेषां लोकपालानां महिमानं यदा आत्मनः तवो योगप्रभावाणां यन्नरिष्यति कस्यचित् इति श्रीमद्भागवते महापुराणे परमहंस्यां संहितायां सप्तमस्कन्धे हिरण्यकशिपुर्वरयाचनं नाम तृतीयो अध्यायः। श्रीहरे नमः श्रीहरे नमः श्रीहरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। अथ चतुर्थोऽध्यायः। नारदवाच एवं रथः सतत्रुधिर् हिरण्यकशिपोरध प्रातस्तपसाद्प्रेतो परंस्तस्य सुदुर्लभान् ब्रह्मोवाच दादे मे दुर्लभा वंशां यान् वृणीषे वरान् मम तथापि विदरां यङ्ग वरान् यदपि दुर्लभान् ततो जगाम भगवान् अमोघ अनुग्रह विभुः पूजितो असुरवर्गेन स्तूयमानः प्रजेश्वरैः एवं लप्तवरो दैत्यो पिप्रत् हेममयं बभुः भगवत्याकरोत्तद्वेषं भ्रातुर्वदम् अनुस्मरन् स विजित्य दिशः सर्वा लोकं च त्रीन् महासुरः देवासुरमनुष्येन्द्रान् गन्धर्वगरुडोरकान् चित्तचारणविद्याधरान् ऋषीन् पितृपदीन् मनुन् यक्षरक्षपिशाचेशान् प्रेतभूतपदीनद सर्वसत्त्वपदीन् चित्वा वसमानीय विस्वजित् जहारलोकपालानां स्थानानि सह तेजस देवोद्यानश्रियाजुष्टम् अत्यास्ते स्म त्रिविष्टवं महेन्द्रभवनं साक्षात् निर्मितं विश्वकर्मणा त्रैलोक्यं लक्ष्म्या यदनम् अत्युवासा अखिलर्तिमत् यत्र वित्रमसोपाना महामारकथा भुवः यत्र स्फटिककुट्यानि वैदुर्यस्तम्भभक्तयः यत्र चित्रविधानानि पद्मराखासनानि च पयप्पेननिवाशय्या मुक्ताधाम परिच्छदः भूजद्भिर्नूपरैर्देव्यः शब्दयन्त्य इतस्ततः तत्र स्थलेषु पश्यन्ति सुदति सुन्दरं मुखं तस्मिन् महेन्द्रभवने महाबलो
महामणा निर्जित लोक एकराट् रेमे अभिवन्त्य अङ्घ्रियुगः सुरादिभिः तदा विदर् ऊर्जित षण्ठशासनः तमङ्गमत्तम मधुनोरु गन्तिना प्रवृत्त ताम्राक्षम् अशेषदिष्ण्यपाः उपासदोपायनं पाणिभिर्विना त्रिभिस्तवो योगबलौजसां पदं जहुर्महेन्द्रासनम् ओजसा स्थितं विश्वावसुस्तुम्बुरुर् अस्मदातयः गन्धर्वसिद्धा ऋषयो अस्तवन्मुहुर् विद्याधरा अप्सरसश्च पाण्डव स एव वर्णाश्रमिभिः क्रतुभिर्भूरिदक्षिणैः युज्यमानो हविर्भागान् अग्रहीत् स्वेन तेजसा अकृष्टपच्या तस्यासीत् शब्दत्वेव वदेमहि तदा कामदुःखात्यस्तु नानाश्चर्यपदं नभः नानाश्चर्यपदं नभः रत्नाकराश्च रत्नौकांस् तत्पत्यश्चोह्रुर्भिः क्षारक्षितक्षौत्र तदिक्षीरा अमृतोदकाः शैलद्रोणिभिराक्रीडम् सर्वस्तुषु गुणान् क्रमाः तदारलोकपालानाम् एक एव पृथक् गुणान् स इत्थं निज्जित खगुबेकराट् विषयान् प्रियान् यथोपजोषं भुञ्चानो न अतृप्यत् अजितेन्द्रियः एवम् ऐश्वर्यमत्तस्य तृप्तस्योश्चास्त्रवर्तिनः कालो महान् व्यदीयाय ब्रह्मसावम् उपेशः तस्योक्तदण्डसंविक्तः सर्वे लोकाः सबालकाः अन्यत्रालप्तशरणः शरणं ययुरच्युतं तस्यै नमो अस्तु काष्ठायै यत्रात्महरिरीश्वरः यत्कत्वा न निवर्तन्ते शान्ता सन्न्यासिनो अमलाः हृदये संयतात्मानः समाहितधियो अमलः उपदस्तु ऋषिकेशं विनित्रा वायुभोजनाः तेषाम् आविरबुद्वाणी अरूपा मेघनिस्पणाः सन्नादयन्ति कगुपः साधूनाम् अभयङ्करी महावैष्णवविधश्रेष्ठाः सर्वेषां वस्त्रवस्तवः मद्दर्शनभिभूतानां सर्वश्रेयोपपत्तये ज्ञातवेदस्य दौरात्म्यं तैदेय्य अपसतस्य च तस्य शान्तिं करिष्यामि कालं तावत् प्रतीक्षत यदा देवेषु वेदेषु घोषविप्रेषु साधुषु धर्मे मयि च विद्वेषः सवा आशु विनश्यति निर्वैराय प्रशान्ताय स्वसुदाय महात्मने प्रह्लादाय यदा दृश्यते अनिष्ये अभिवरोज्जितं नादुवाच इत्युक्त्वा लोकगुरुणा तं प्रणम्य दिवौकसः न्यवर्तन्त गदोद्वेग मेणिरच्च असुरं हतं तस्य दैत्यपदेः पुत्र चत्वारः परमाद्भुताः प्रह्लादो अवुन्महांस्तेषां गुणैर्महदुपासकः ब्रह्मण्यः शीलसम्पन्नः सत्यसन्तो जितेन्द्रियः आत्मवत् सर्वभूतानाम् एकः प्रियसुहृत्तमः दासवत् सन्नदाद्यङ्घ्रिः पितृवत् दीनवत्सलः प्रातृवत् शत्रुषे स्निग्धः गुरुषु ईश्वरभावनः इत्यात्तरूपजन्माट्यो मानस्तम्भविवर्जितः न त्यक्तचित्तो व्यसनेषु निःस्पृहः श्रुतेषु दृष्टेषु गुणेषु अवस्थदृक् तान् त्रयप्राणशरीरदेहि सदा प्रशान्तकामो रहिता असुरो असुरः यस्मिन् महद्गुणा राजन् गृह्यन्ते कविभिर्मुहुः नदे अधुना अभिधीयन्ते यदा भगवतीश्वरे यं साधुकादा सति विभव अभिसुरा नृप प्रतिमानं प्रकुर्वन्ते किमुदान्ये भवातृषः गुणैरलम् असङ्ख्ययेत् माहात्म्यं तस्य सूच्यते वासुदेवे भगवते यस्य नैसर्गिकी रतिः यस्तक्रीडनको बालो जडवत्तन्मनस्तया कृष्णग्रहगृहीतात्मा न वेद जगदितृषम् आसीन पर्यटन अश्नन् शयानः प्रविवन् ब्रुवन् नाणसन्तप्त एदानि गोविन्द परिरम्भितः क्वचित् वदति वैकुण्ठ चिन्ता शबलचेतनः क्वचित् हसति तच्चिन्ता ह्लाद उद्गायति क्वचित् नदति क्वचित् उत्कण्ठ विलज्ज नृत्यति क्वचित् तद् भावनायुक्त तन्मयो अनुचकारः क्वचित् उत्पुलकस्तूष्णीम् आस्ते संस्पर्श निर्वृतः अस्पन्द प्रणयानन्द सलिला अमिलिदेक्षणः स उत्तमश्लोक पदारविन्तयोन् निषेव्य अकिञ्चन सङ्कल्पतया तावन् परां निर्वृतिम् आत्मनो मुहुः दुत्सङ्गदीनान्यमनश्रमं यदात् तस्मिन् महाभागवतो महाभागे महात्मनि हिरण्यकशिपु राजन् अकरोत् अहमात्मजे युधिष्ठिरोवाच देवर्षे यदिच्छामो वेदितुं तव सुब्रत यदात्मजाय सुप्ताय पिता दात् साधवे शकं पुत्रान् विप्रतिकूलान् स्मान् पितरः पुत्रवत्सलः
उपालभन्ते शिक्षार्थं नैवाकम् अपरो यदा किमुदा अणुवशान् साधु तादृशान् गुरुदेवतान् एतत् कौतूहलं ब्रह्मन् अस्माकं विदम प्रभो पितुपुत्राय यत् तेषु मरणाय प्रयोजितः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे प्रह्लादचरिते चतुर्थो अध्यायः। अथ पंचमाध्यायः श्री हरे नमः श्री हरे नमः श्री हरे नमः गोपिका जीवनस्मरणं गोविंद गोविंद। अथ पंचमाध्यायः नारदोवाच पौरोहित्याय भगवान् व्रतकाव्य कलासुरैः षण्डामर्कौ सुतौ तस्यः दैत्यराज गृहान्तिके तौ राज्ञा प्राविदं बालं प्रह्लादं नयकोविदं पाडयामासुदुः पाडयामासुदुः पाडया अनन्या असुरबालकान् यत् गुरुणा प्रोक्तं शुश्रूवे अनुपपाड च न साधु मनसा मेनहे स्वपर असत् ग्रहाश्रयम्। एकदा असुरात् पुत्रम् अंगमारोप्य पाण्डव पप्रच्छ कथ्यतं वत्स मन्यते साधु यद्भवान्। प्रह्लादोवाच तत्साधु मन्ये असुरवर्यदेहिनां सदा समुत्तिक्तधियाम् असद्ग्रहात् हित्वात्मपादं गृहमन्दकोपं वनं गदो यत् हरिमाश्रयेत्। नारदोवाच श्रुत्वा पुत्रगिरो दैत्यः परपक्षसमाहिताः जहास बुद्धिर्बालानां विद्यते परबुद्धिभिः सम्यक् विदाद्यतां बालो मुरुगेः त्वजादिभिः विष्णुपक्षः प्रतिच्छन्ने न विद्येतास्त्य दीर्घ्यता। गृहमानीतमाहूय प्रह्लादं दैत्ययाजकाः प्रशस्य श्लक्ष्णया वाचा समपृच्छन्त सामभिः वत्सप्रह्लादपत्रन्ते सत्यं कथय मामृषा बालानदी पुरस्तुभ्यं येष बुद्धिविपर्ययः बुद्धिभेदपरकृत उदाहोदे स्वदो अभवत् वन्यनां श्रोतकामाणां गुरूणां कुलनन्तन। प्रह्लादोवाच स्वपरश्चेद्य असद्ग्राह पुंसां यन्मायया कृतः विमोहितधियां दृष्टस्तस्मै भगवते नमः। स यदानुव्रतः पुंसां पशुबुद्धिर्विपद्यते अन्य एष तदान्यो अहमिति वेदकथासति। स एष आत्मा स्वबलेति अबुद्धिभिर्दुरत्यय अनुक्रमणो निरुप्यते। मुख्यन्ति यत्पद्मने वेदवादिनः ब्रह्मादयो ह्येष वृणत्ति मे मतिं यदा भ्राम्यत्ययो ब्रह्मन् स्वयम् आकर्षसन्निधौ तदा मेह विद्यते चेत् चक्रवाणिर्यथुर्चया। नारदोवाच एतावत् ब्राह्मणयोक्त्वा परराम महामतिः तम निर्वक्ष्याद कुपितः स दीनः राजसेवकः आनीयताम् अरे वेत्रम् अस्माकम् आयशस्करः कुलाङ्गारस्य दुर्बुद्धेश्चतुर्थो अस्योदितोतमः तैतेय चन्दनवने जादो अयं कण्डकत्रमः यन्मूलपरसोर् विष्णोर्नालायुधो अर्भकः इदिदं विविधोपायर् वेषयं तज्जनादिभिः प्रह्लादं ग्राहयामास। श्रीवर्कस्य उपपादनं तदयनं गुरुज्ञात्वा ज्ञातज्ञेयश्चतुष्टयं दैत्येन्द्र दर्शयामास। मातृमृष्टम् अलङ्कृतं पादयो पतितं बालं प्रतिनन्द्य आशिषासुरः परिष्वज्य चिरं दद्यां परमामाप निर्वृतिम् आरोप्य अङ्गमवक्राय मूर्तिन् अश्रुकलाम्बुभिः आसिञ्चन् विकसत् वक्त्रमिदमाह युधिष्ठिर। आरोप्यम् अङ्गमवक्राय मूर्तिन् अश्रुकलाम्बुभिः आसिञ्चन् विकसत् वक्त्रमिदमाह युधिष्ठिर। हिरण्यकशिपुरुवाच प्रह्लादानुच्यतां दाद स्वदीतं किञ्चिदुत्तमं काले नैदावता आयुष्मन् यथशिक्षन् गुरोर्भवान्। प्रह्लादोवाच श्रवणं कीर्तनं विष्णोः स्मरणं पादसेवनम् अर्चनं वन्दनं दास्यं सख्यम् आत्मनिवेदनम् इति पुंसार्पिता विष्णोः भक्तिश्चेन्नवलक्षणा क्रियते भगवद्यत्ता तन्मये अधीतमुत्तमम्। प्रह्लादोवाच श्रवणं कीर्तनं विष्णोः स्मरणं पादसेवनम् अर्चनं वन्दनं दास्यं सख्यम् आत्मनिवेदनम् इति पुंसार्पिता विष्णु भक्तिश्चेन्नवलक्षणा क्रियते भगवद्यत्ता तन्मये अधीतमुत्तमम्। संज्ञेदत्त सुतवचो हिरण्यकशिपुस्तदा गुरुपुत्रामुवाचेदं वृषा प्रस्फुरिदादरः ब्रह्मवन्तो किमेदत्ते विवक्षं शयदा सदा असारं ग्राहितो बालो माम् अनातृत्य दुर्मदे सन्ति ह्यसाधवो लोके दुर्मैत्राश्चत्मवेशिनः।
देशाम् उदैत्यकं काले रोगपातकिनामिव गुरुपुत्रोवाच न मत्प्रणीतं न परप्रणीतं सुतो वदत्येष दवेन्द्रशत्रु नैसर्गिकगीयं मदिरस्य राजन् नियच्च मन्यं कदतः स्मन्वमानः तादवाच गुरुणैव प्रतिप्रोक्तो भूय आहासुरत्सुतं न चेत् गुरुमुखीयं ते कुतो अपत्रासति मदिः प्रसादवाच मदिर्न कृष्णे परतस्वदो वा यदो अभिपत्येद गृहप्रदानाम् अदान्तगोभिर्विशदां तमिश्रं पुनश्चर्विदचर्वणानाम् अदे विदुस्वात्तगतिं हि विष्णुं दुराशया ये बहिरत्तमानः अन्त यदान्तरुपनीयमाणाम् वाचिसतन्त्याम् उरुदाम्नि बत्ताः नैषां मदिस्तावद् उरुक्रमाग्रिं स्पृशत्यनत्तापकमो यदत्तः महीयसं पादरजोभिषेकं निष्किञ्चनानं न वृणीत यावत् त्यक्त्वोपरतं वक्त्रं हिरण्यकशिपूरुषा अल्दिकृतात्मा स्वोत्सङ्गान् निरस्क्यत महीदले आहामश्वरुषाविष्टः कषायीभूतलोचनः पत्यदम् आस्वयं वत्यो तित्सारयत नैरुदाः अयं मे भ्रातृः असो अयं हित्वा स्वान् सुहृद अधमः पितृव्यन्थुर्य पादौ विष्णुदासवत् विष्णुर्वा सात्वसौ किं नु करिष्यत्य असमञ्जसः सौहृदं दुश्चजं पितुर् अहात्य पञ्चहायणः पदो अप्यपत्यम् हितकृत्योदौषधं स्वदेहजो अप्यामय वत्सुदो अहितः चिन्त्यात् तदङ्गं यदुदात्मनो अहितं शेषं सुखं जीवधे यत्विवर्जनात् सर्वैरुभायैर्हन्तभ्यः सम्भोज शयनासनैः सुहृलिङ्गतरः शत्रुर्मुनिर्दुष्टमिवेद्रियं नैरुतस्ते समादिष्टा भद्रा वै शूलबाणैः दिक्पदंश्च कराळस्या ताम्रास्मश्रु शिरोरुहा तदन्तो भैरवान् नादं चिन्तिपिन्तीदिवादिनः आसीनं चाहणच्छूले प्रह्लादं सर्वमर्मसु परे ब्रह्मण्यनित्यस्ये भगवत्यखिलात्मने युक्तात्मन्यबला आसन् अभुन्यस्येव क्षत्रियाः प्रयासे अवहते तस्मिन् दैत्येन्द्रपरसंगितः चकार तत्वदोपायान् निर्बन्धेन युधिष्ठिर दिक्कजैतन्दशुकश्च अभिचारावपादनैः मायाभिः सन्निरोधश्च वरदानिरभोजनैः हिमवायुभग्ने सलिले पर्वताक्रमणैरपि न शशाक यदा हन्तम् अभावम् असुरसुतं चिन्तां दीर्घतमां तत्कर्तुं नाप्यपत्यत एष मे बह्वसो असाधुक्तो वधोपायश्च निर्मितः तैस्ते द्रोहिर्असद्धर्मैर्मुक्तः स्वेनैव तेजसा वर्तमान अविदूरे वै बालो अजडधीरयन् न विस्मरति मे अनाद्यं शुनश्चैव इव प्रभुः अप्रमेय अनुभावो अयम् अहुतचित् वयो अमरः पूर्णमेतद्विरोधेन वृत्तिर्मे भविता न वा इदं चिन्तया किञ्चित् म्लान श्रियम् अधोमुखं चण्डमार्गावौसनसौ विविक्त इति शोचतुः इदं त्वयैकेनः जगत्त्रयं विजृम्भणस्तत्रस्तसमस्तदिष्ण्यपं ततस्य चिन्त्यम दवनाद चक्ष्महे न वै शिशूनां गुणदोषयो पदम् इमं तु पाशिर्वर्णस्य बत्वा यदेहिर्वेदो न पलायदे यदा प्रत्यस्य पुंसः वयसा आर्यसेवैः यावत् गुरुर्भार्गव आगमिष्यति तदेति गुरुपुत्रोक्तम् अनुज्ञायेदम् अब्रवीत् तदेति गुरुपुत्रोक्तम् अनुज्ञायेदम् अब्रवीत् धर्मा हि अस्य उपदेष्टव्या राज्ञा ये गृहमेदिनां धर्ममत्तं च कामं च निद्रामं चाणुपूर्वशः प्रह्लादा योषदु राजन् प्रश्रिया वणदायच्च यदा त्रिवर्गम गुरुभिर् आत्मनः उपशिक्षितं न साधुमेने तच्चक्षाम त्वन्त रामो उपवर्धिताम् यदा आचार्य परावृत्तः गृहमेदीयकर्मसु वयस्यैर् बालकैस्तत्रः सोबहूतः प्रदक्षिणैः आदत्तान् लक्ष्मया वाचः प्रत्यापूय महाबुधः उवाच विद्वांस्तन्निष्ठां कृपया प्रहसन्निव देदुः तद्गौरवात् सर्वे त्यक्तक्रीडा परिच्छदाः बालाना दूषित दियो त्वन्तरामे हृदयैः पर्युपासद राजेन्द्र तन्यस्त हृदयक्षणः ताणः करुणो मैत्रो महाबाहवदो असुरः
इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे प्रह्लादानुचरिते पंचमो अध्यायः। श्रीहरये नमः, श्रीहरये नमः, श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। अथ षष्ठ अध्यायः प्रह्लादुடைய उपदेशम्। अथ षष्ठ अध्यायः प्रह्लादोवाच कौमार आचर्यवाक्यो धर्मान् भागवतानिह दुर्लभं मानुषं जन्म तदपि अध्रुवम् अर्थदं यदा हि पुरुषस्यः विष्णोः पादोपसर्पणं यदेष सर्वभूतानां प्रिय आत्मेश्वरः सुहृत् सुखम् ऐन्द्रियकं दैत्य देहयोगेन देहिनां सर्वत्र लप्यते दैवात् यदा दुःखमयत्नतः तत्प्रयासो न कर्तव्यो यदा आयुर्व्ययः परं न तदा विन्दते क्षेमं मुखन्तचरणाम्बुजं ततो यदेते कुशलः क्षेमाय भयमाश्रितः शरीरं पौरुषं यावन्न विपद्येते पुष्कलं पुंसो वर्षशतं स्यायुस्तदर्थं वा अजितात्मनः निष्फलं यतोऽसौ रात्र्यां शेरे अन्तं प्रापितस्तमः मुक्तस्य बाल्ये कौमारे क्रीडतो यादि विंशतिः जरया क्रस्तदेहस्य यात्यकल्पस्य विंशतिः दुराभूरेण कामेन मोहेन च बलियसा शेषं गृहेश सक्तस्य प्रमत्तस्य अवयादिः को गृहेश पुमान् सक्तम् आत्मानम् अजितेन्द्रियः स्नेहभाषे दृढर्भक्तम् उत्सहेद विमोचितं कोन्वर्त दृष्टां विसृजेत् प्राणेभ्य अविर्ययीप्सितः यं क्रीणात् अशुभिः प्रेष्टे तस्करः सेवकोपणिक् कथं प्रियाया अनुगम्बितायाः सङ्गं रहस्यं रुचिरांश्च मन्त्रान् सुहृत्युच्च स्नेहसितः शिशूनां कलाक्षणानाम् अनुरक्तचित्तः पुत्रान् स्मरंस्त दुहितृहृदयः प्रातरं स्वसुर्वा पितरौ च दीनौ पुरुषान् वनोक्त्योर् परिच्छतांश्च प्रत्यश्च कुल्यः पशुभृत्यवर्गान् त्यजेद कृतिवेहमाणः कर्माणि लोभात् अविदुक्तकामः औपस्त्यजह्यं बहुमान्यमाणः कथं विरज्येत तुरन्तमोहः कुटुम्बपोषाय वियन्निचायुर् न बुध्यते अर्थं विहतं प्रमत्तः सर्वत्र तापत्रय दुःखितात्मा निर्विद्यते न स्वकुटुम्बरामः वित्तेषु नित्य अभिनिविष्टचेद यत्त्वं च दोषं परिवृत्तहर्तुः प्रत्येक चातप्य अजितेन्द्रियस्तत् अशान्तकामो हरदे कुटुम्बे विद्वान् अवित्तं धनुजा कुटुम्बं पुष्टं स्वलोकाय न कल्पते वै यस्वीय पारक्य विभिन्नभावस्तम प्रपद्येत् यदा विमूढः यदो न कश्चित् क्वच किं कुत्रचित् वा दीनः स्वमात्मानम् अलं समर्थः विमोचितं कामदृशां विहार क्रीडा मृगो यन्निकटो विसर्गः तदो विदरात् परिहृत्य दैत्येषु सङ्गं ऋषियात्मकेषु उपेद नारायणम् आदिदेवं स मुक्तसङ्गैर्इषितो अपवर्गः न ह्यच्युतं प्रीणयदो भक्वायसो असुरात्मजाः आत्मत्पात् सर्वबोधानां सिद्धत्पादिः सर्वतः परावरेषु बोधेषु ब्रह्माण्डस्थावरादिषु भौतिकेषु विकारेषु बोधेष्पदमहस्युच्च गुणेषु गुणसाम्यच्च गुणव्यधिकरे तदा एक एव परो ह्यात्मा भगवान् ईश्वरो अव्ययः प्रत्येगात्मस्वरूपेण दृश्यरूपेण च स्वयं व्याप्य व्यापक निर्देश्यो क्षणित्यस्यो अविकल्पितः केवल अनुभव आनन्दस्वरूपः परमेश्वरः माया अन्तर्हृदैश्वर्ये ईयते गुणसर्गया तस्मात् सर्वेषु बोधेषु दयां कुरुत सौहृदम् आसुरं भावमुन्मुज्य यया दुष्यत् अधोक्षजः दृष्टस्य तत्र किम् अवलप्यम् अनन्त आद्ये किं गुणव्यधिकराधिक ये सुसिद्धाः धर्मादयः किम् अहुरेण च काङ्क्षितेन सारं जुषम चरणयोरुपगायतां नः धर्मार्थकाम इति यो अभिहितस्त्रीवर्गं दीक्षात्रये नयदमौ विविधाच्च वार्ता मन्ये तदेतत् अखिलं निगमस्य सत्यं स्वात्मार्पणं स्वसुहृतः परमस्य पुंसः ज्ञानं तदेतत् अमलं दुरभावमाह नारायण नरसख किल नारदाय एकान्तिनं भगवतस्य तत् अकिञ्चनानां पादारविन्तरजसा आप्लुत देहिनां स्यात् श्रुतमेतन् मया पूर्वं ज्ञानविज्ञानसंयुतं धर्मं भागवतं श्रुतं नारदात् देवदर्शनात् दैत्यपुत्र ऊचुः प्रसादत्वं वयं चापि न अर्थे अन्यं विद्महे गुरुम् एतत्यं गुरुपुत्राभ्यां बालानाम् अभिहीश्वरौ बालस्य अन्धपरस्तस्य महत्सङ्गो दुरन्वयः चिन्तिन संशयं संय स्याच्चेत् विश्रम्भकारणम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे प्रह्लादानुचरिते षष्ठ अध्यायः। श्रीहरये नमः, श्रीहरये नमः, श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। अथ सप्तमोऽध्यायः। नारदोवाच एवं दैत्यसुतैः पृष्टो महाभागवतोऽसुरः उवाच स्मयमाणस्तस्मरन्
पतनुभाषितं प्रहदवाच प्रति प्रस्थिते अस्माकं तपसे मन्द्राचलं वित्योत्तमं परं चक्रोत् विबुधा दानवान् प्रति पिपीलिकैर् अहिरिव दृष्ट्यः लोकोपधावनः पावेन पाव अभक्षीति वादिनो वासवातयः तेषाम् अधिबलोद्योगं यशां आसुरयूतवाः पत्यमानः सुरैर्भेदा तत्रभः सर्वतोदिशं कालत्रपुत्र मित्राप्तान् गृहान् पशुपरिच्छदान् नावेक्षमाणस्तत्परिदाः सर्वे प्राणपरित्सवः यलं राजशिबिरम् अमरा जयकाङ्क्षिणः इन्द्रस्तु राजमहिषीं मातरं मम चाक्रहीत् नीयमाणं भयोत्विग्नां रुदतिं पुररीमिव यथोच्चया आगतस्तत्र देवर्षि तदृशे पदि प्राहमैनां सुरवदे नेतुमर्हस्य अनाकसं मुञ्च महाभाग सतिं परपरिग्रहम् इन्द्रवाच आस्ते अस्त्यः जडरे वीर्यम् अविशक्यं सुरत्वशः आस्यदं यावत् प्रसवं मोक्षे अर्थपदवीं गतः ताद्वाच अयं निष्किल्बिषः साक्षान् महाभागवतमहान् त्वया न प्राप्स्यते संस्थाम् अनन्त अनुचरो बलि इत्युक्तस्तं विहायेन्द्रो देवर्षेर्माणयन्वचः अनन्तप्रियभक्तेघ्नां परिक्रम्य दिवं ययो तदो न मातरं ऋषिः समानीय निजाश्रमम् आस्वास्येहोष्यतां वत्स यावत् ते भर्तुरागमनः तदेत्यवात्सित् देवर्षिरन्ति सात्यहुदोपय यावत् दैत्यपतिर्घोरात् तपसो न न्यवर्तत ऋषिं पर्यचरत् तत्र भक्त्या परमया सति अन्तर्भक्तिस्वगर्भस्य क्षेमायश्च प्रसूतये ऋषिकारणिकस्तस्यः प्रादात् उभयम् ईश्वरः धर्मस्य तत्त्वं ज्ञानं च माम् अप्युत्तिष्य निर्मलं तत्त्वकालस्य तित्कत्वात् स्त्रीत्वान् मादुस्तिरोदते ऋषिणा अनुगृहीतं मां नादनाप्त्यजहात् स्मृतिः भवताम् अभिभूतान् मे यदि श्रद्धते वचः विशारदे देहि श्रद्धादः श्रीबालानां सभेयद जन्मात्याव षडिमे भावा दृष्टादेहस्य दात्मनः फलानामिव वृक्षस्य कालिनिस्परमूर्तिनाम् आत्मा नित्य अव्ययः शुद्ध एकैक्षेत्रस्य आशयः अविक्रियः स्वदृक् हेतुर्व्यापको असङ्ख्यानावृतः एतद्पादशभिर् विद्वान् आत्मनो रक्षणे परिः अहममेत्यसद्भावं देहादो मोहजं त्यजेत् स्वर्णं यदा क्रावसि हेमकारः क्षेत्रेषु योगैः तत् अभिज्ञा आप्नुयात् क्षेत्रेषु देहेषु तदा आत्मयोगिर् अध्यात्मवित् ब्रह्मगतिं लभेत् अष्टप्रकृतयः प्रोक्तस्त्रय एव हि तत् गुणाः विकारषोडशाचार्यैः पुमानेक समन्वयात् देहस्तु सर्वसद्गादो जगत् तस्तुरिति पिता अत्रैव मृत्युः पुरुषो नेदित्येतत् त्यजन् अन्ध्यव्यतिरेकेण विवेकेन उषदा आत्मना सर्गस्थान समां नायेत् विमृशद्भिर् असत्परैः सर्गस्थान समां नायेत् विमृशद्भिर् असत्परैः बुद्ध्यजागरणं स्वप्नः ससुप्तिरिति वृत्तयः दा येनैव अनुभूयन्ते स्व अध्यक्षपुरुषपरः येभिस्त्रीवर्तैः पर्यस्तैर्बुद्धिभेदैः क्रियोद्भवैः स्वरूपम् आत्मनः बुध्येत् गन्धर्वायम् इवान्वयात् एतद्वारो हि संसारो गुणकर्मनिबन्धनः अज्ञानमूलो अपार्थो अभिपुंसः स्वप्न इवेश्यते तस्मात् भवद्भिः कर्तव्यं कर्मणां त्रिगुणात्मनां बीजनिर्हरणं योगः प्रवाहोपरमोदयः तत्र वाय सहस्राणामयं भगवदोदितः यदेश्वरे भगवती यदा यैरञ्जसा रतिः पुरुषश्रेयाभक्तिः सर्वलप्तार्पणेन च संज्ञनः साधुभक्तानाम् ईश्वर आराधनेन च क्षत्रिय तत्कथायां च कीर्तनैर्गुणकर्मणां तत्पदाम्बुरुहद्यानात् तल्लिङ्गेक्ष अर्हणादिभिः परिसर्वेषु बोधेषु भगवान् आस्त ईश्वरः इति भूतानि मनसा कामस्तैः साधु मानयेत् एवं निर्जितषट्वर्गैः क्रियते भक्तिरीश्वर वासुदेवे भगवति यया संलभते दर्दिं यशं च कर्माणि गुणान् अतुल्यानि वीर्याणि लीला धनुभिः विकृतानि
यदादि हर्षोत् पुलकाश्च गद्गदं पुरत्कण्ड उद्गायति रौदि नृत्यति प्रोद्गन्ध उद्गायते रौदि नृत्यति यदा ग्रहग्रस्त इव क्वचित् यदा ग्रहग्रस्त इव क्वचित् असत् आक्रन्दते ध्यायते वन्तते जनं मुहुस्वसन्मभक्ति हरे जगत्पदे नारायणेत्यात्ममदिर्गतत्रवः तदा पुमन्मुक्तसमस्तबन्धनस्तद्भाव अनुकृत आशयाकृतिः यद्दत्तबीजा अनुसयो महीयसः भक्तिप्रयोगेण समेत्यदोक्षजम् अदोक्षजालम्बम् इहा अशुभात्मनः शरीरिणः संस्कृतिचक्रसाधनं तद्ब्रह्मनिर्वाणं सुखं विदुर्बुधस्ततः भजत्वं तदये हृदिश्वरं वो अधिप्रयासो असुरबालः हरेरुपासने स्वे हृदि चित्रवत् सतः स्वस्यात्मनः सखिरशेषदेहिनां सामान्यतः किं ऋषियोपपातनैः रायकलत्रपशवः सुधादयो गृहामहि कुञ्जरकोशबोधयः सर्वे अर्थकामः क्षणभङ्गुरायुषः कुर्वन्ति मत्यस्य कियत् प्रियं चलाः एवं हि लोकः कृद्भिः कृता अमि सयैष्णवः साधिशयानव निर्मलः तस्मात् अदृष्टस्वतदोषणं परं भक्त्यैकयेशं भजदात्मलप्तये यदत्यर्थ्येः कर्माणि यत्मान्यशत्रुन्नरः करत्यदः विपर्यासम् अमोघं विन्तते फलं सुखाय दुःखमोक्षाय सङ्कल्प इह कर्मिणः तदा आप्नोति ह्यया दुःखमणिहया सुखाव्रतः कामान् कामयदिः काम्ये यदत्तमिह पुरुषः सवे देहस्थपारक्यो बङ्गुरो यात्युपैदि च किमुः व्यवहिता अवत्य तारागारधनादयः राजं कोशं गजामात्य प्रत्याप्ता ममतास्पदः किमेदैरात्मनस्तुष्टिः सखदेहेन न स्पर्हि अनर्थैरर्थसङ्गासे नित्यानन्दं महोददेः निरुच्यतामिह स्वार्थः कियान् देहप्रदो असुराः विषयगादिषु अवस्थासु क्लिश्यमानस्य कर्मभिः कर्माणि आरभ्यते देहेनात्मा अनुवर्तिना कर्मभ्यश्च धनुदेः देहमुपयम तु अविवेकतः तस्मात् अर्थस्य कामश्च धर्मश्च यत् अभाषयः भजदान् ईहया आत्मानम् अनीहं हरिमीश्वरं सर्वेषामपि बोधानं हरिरात्मेश्वरप्रियः बोधिर्महद्भिः स्वकृतैः प्रधानं जीवसंस्थितः देव असुर मनुष्य वा यक्ष गन्धर्व एव च भजन् मुकुन्दचरणं स्वस्तिमान् स्यात् यदा वयं नालं त्रिजत्वं देवत्वं ऋषित्वं वा असुरात्मजः क्रीडनाय मुकुन्दस्य न वृत्तं न बहुज्ञता न दानं न दभो नेज्य न युज्य न शौचं न ददानि च प्रियते अमलया भक्त्या हरिरन्यत् विडम्बनं तदो न दानं न दभो नेज्य न शौचं न व्रतानि च प्रियते अमलया भक्त्या हरिरन्यत् अन्यत् विडम्बनं न दानं न दभो नेज्य न शौचं न व्रतानि च प्रियते अमलया भक्त्या हरिरन्यत् विडम्बनं तदो हरो भगवती भक्तिं कुरुदानवः आत्मा उपमन्येन सर्वत्र सर्वभूतात्मनीश्वरे दैत्य यक्षरक्षांसे स्त्रियः सूत्र प्रजोकसः मघा पावजीवः सन्ति सच्चिदामकराः वेदावणेव लोक अस्मिन् वंशः स्वार्थपरस्पृतः एकान्तभक्तिर्गोविन्ते यत् सर्वत्र तदीक्षणम् एकान्तभक्तिर्गोविन्ते यत् सर्वत्र तदीक्षणम् एकान्तभक्तिर्गोविन्ते यत् सर्वत्र तदीक्षणम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे प्रहलाद अनुचरिते दैत्यपुत्र अनुशासनं नाम सप्तमो अध्यायः श्रीहरे नमः श्रीहरे नमः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द श्रीमद्भागवते सप्तमस्कन्धे अध्यायः अधाष्टमोऽध्यायः नारदोवाच अतैत्यसुतः सर्वे श्रुत्वः तदनुवर्णितं चक्रुः निरवत्यात्मानैव गुरुवाणशिक्षितं श्रीहरे नमः श्रीहरे नमः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द अष्टमोऽध्यायः नारदोवाच अतैत्यसुतः सर्वे श्रुत्वः तदनुवर्णितं चक्रुः निरवत्यात्मान् नैव कुर्वणि शिक्षितम् अदाचार्यसुतस्तेषां बुद्धिमेहान्तं संस्थिताम् आलक्ष्य वेदस्त्वरितो राक्षः आवेदयत्यदा श्रुत्वा तत्प्रियं तत् अप्रियं दैत्यो दुत्सहं तनयानयं कोपावेश शरत्कात्रवृत्तं हन्तुं मनोददे क्षिप्तः वर्षया वाचा प्रह्लाद मददर्पणम्
आहेक्षमाणः पावेनः तरश्चेनेन चक्षुषा तस्या वणतं तान्तं पत्ताञ्जलिम् अवस्थितं सर्वपदा हदैव स्पसन् प्रकृतितारुणः हे दुर्विनीता मन्दात्मन्ने कुलभेदगरातम स्तप्तमच्चासनोत्तक्तोदोदं नेष्य त्वात्ययमक्षयं प्रत्यस्य यस्य कम्बन्ते त्रयो लोकः सहेश्वरः अस्य मे अविदवन्मूढ शासनं किं बलो अत्यकाः प्रहलादोवाच न केवलं मे भवतस्य राजन् तवै बलं बलिनां सा चापरेषां परे अवरे अमि स्तरजङ्गमाये ब्रह्मादयो येन वशं प्रणीतः स ईश्वरकाल उरुक्रमो असौ ओजसः सत्त्वबलेन्द्रियात्मा स एव विश्वं परमस्वशक्तिभिः सुजत्यवत्यत्ति गुणत्रयेशः दख्यासुरं पावमिमं त्वमात्मनः समं मनो तत्स्वनः सन्ति वित्विषः हृदे अजितात्मन उत्पतस्थितात् तत्ति क्षणं तस्य महत् समर्पणं तस्मिन् पुरा षण्ण विजित्य लुम्पदो मन्यन्त एके स्वजिता दिशो दश जितात्मनं चिज्ञस्य समस्य देहिनां साधो स्व मोहप्रभवा कुतपरे हिरण्यकशिपुर्वाच व्यक्तं त्वं मत्कामासि इव आदिमात्रं विगत्तसे मुमुक्षूणां हि मन्दात्मन नरस्योर्विप्लवागिरः यस्त्वया मन्दभक्त्योक्तो मदञ्जो जगदीश्वरः होसो यदि स सर्वत्र कस्मात् स्तम्भे न दृश्यते सो अहं विगतमानस्य शिरकायात् हरामि ते कोपायेन हरिस्ताप्य यस्य शरणमीप्सितम् एवं दुरुक्तैः मुहुरत्तयन् ऋषः सुदं महाबाहवदं महा असुरः खड्गप्रकृत्योत्पत्तिदो वरासनात् स्तम्भं तदा अधिबलस्वमुष्टिना तदैव तस्मिन् निनदो अधिभीषणो अवो येन अण्डखडाहमस्फुटत् यं वै स्वदश्न्यो उपगतं त्वजादयः श्रुत्वा स्वदामप्यय अङ्गमेनिरे स विक्रमपुत्रवदेप्सुरोजसा यशं निह्राद अपूर्वमद्भुतम् अन्धसभायं सतदर्श तत्पदम् विगत्रसूर्येण सुरारियूतवः सत्यं विदादं निजविद्यभाषितं व्याप्तिं च भूतेषु अखिलेषु चात्मनः अदृश्यम् अत्यद्भुतरूपमुत्वहन् स्तम्भे सभायं न मृगं न मानुषं ससत्त्वमेनं परितो अविपश्यन् स्तम्भस्य मत्यादनु निर्जिहाणं नायं मृगो नापि नरो विचित्रम् अहोगि मेदन् नृमृगेन्द्ररूपं मीमांसमाणस्य समुत्थितो अक्तदो नृसिंहरूपस्तदलं भयानकं तदत्त चामिकिरचण्डलोचनं स्फुरत् सडाकेसरजुम्बिदारणं करालदंष्टं करवालचञ्चल क्षुरान्त जिह्वं प्रकुटिमुखोल्पणं सप्तत्वकर्णं गिरिकन्दरात्पुतं व्याप्तस्यनासम् अणुभेदभीषणं दिविस्पृशत् कायम् अरिदीर्घबीभरं ग्रीवोर्वक्षस्थलम् अल्पमध्यमं चन्द्रांशु कौरैर्चुरिदं धनुरुहैर् विश्वकुजानेकशतं नखायुधं दुरासदं सर्वनिजेतरायुधः प्रवेगवित्रावितदैत्यदानवं तायेन मे अयं हरिणा उरुमायिना पदसमृद्धो अनेन समुद्यतेन किम् एवं प्रवं स्तप्यापदत् कदा युधो नदन् नृसिंहं प्रति दैत्यकुञ्जरः अलक्षितो अग्नौ पद्मपदङ्गमः यदा नृसिंहोजसि स्व असुरस्तदा तदत्विचित्रं खलु सत्त्वदामणिः स्वतेजसा योनु पुराविपत्तमः पद अविपत्याप्यहणन् महासुरो रुषा नृसिंहं पदयोर्वेगया तं विक्रमन्तं सकतं गदाधरोः महोरकं ताक्ष्यत्सुतो यदा गृहीत् स तस्य हस्तोत्कलितस्तदासुरो विक्रीडितो यद्वदहिर्गरुत्पदः असत्त्वमन्यन्त हृदौ सो अमराः अनच्यदा भारत सर्वदिष्ट्यवः तं मञ्जमाणो निजवीर्यशङ्कितं यत्हस्तमुक्तः हरिं महासुरः पुरस्तमासज्जत गड्गचर्मणि प्रकृत्यवेकेण जितश्रमो मृदे तं शेणवेगं सरसन्द्रवत्नभिश्च चरन्तमच्चित्रमुपद्यतो हरिः कृत्वाट्टहासं करमुत्स्वनोल्पणं निमीलिताक्षं च गृहे महाजवः विश्वत्स्फुरन्तं ग्रहाणादौरं हरिर्व्यालो यतः आगं कुलिसाक्षतत्वचं वाद्यूर आवात्य तदारलीलिह नखैर्यदा किं गरुडो महाविषं संरम्भ दुष्प्रेक्ष्य कराललोचनो व्याद्दाननान्तं विलिहन् स्वजिह्वया असुक्लवात् दारुण केसराननो
यदान्त्रमाळि त्रिभहन्त्यया हरिः अहं गुरोत्पाडितः हृत्सरोरुहं विसृज्य तस्य अनुदायुधान् अहं समन्ताण्ड नखशस्त्रपाष्टिभिः द्वदण्डयूध अणुपदान् सहस्रशः षडावधूत जलदा परावदन् प्रहाश्च तत्पृष्टि विमुष्टरोचषः अम्बोदह्यः स्वास हदा विचक्षुभुः दह्रादबीदा दिगिवा विचक्षुषुः चौस्तत् षडर्द क्षिप्त विमानसङ्कुल त्वत्सत्पदाक्ष्माच्च पदादिपीडिता सैरा समुत्पेत रमुष्य संहसा तं तेजसा कं खगुबोर्णरेजरे ततः सभायामुपविष्टमुत्तमे ध्रुवासने सम्प्रत तेजसां विभम् अलक्षितत्वैरदं मन्त्यवर्षणं प्रचण्डवक्त्रं न पपाच कश्चन प्रसंजलोकत्रयमस्तकज्वरं तमादिदैत्यं हरिण हदं मृदे प्रहस्य वेहोद्य कलिदाननामुहुः प्रसूनवर्षे पौरुषसुरस्त्रिः तदा विमाना बलिभिर्नभस्थलं चतुर्क्षतां सङ्कुलमासनागिनां सुरानहातुन्दभयो अध जग्निरे गन्धर्वमुख्यनरुदजगस्त्रियः तत्रोपप्रज्य विबुधा ब्रह्मेन्द्रः गिरिशातयः ऋषयपितरसित्ता विद्यातरमहोरगः अणवप्रजानां पतयो गन्धर्वाप्सरसाचारणः यक्षा किंपुरुषास्ताद वेदालः सिद्धकिन्नरः ते विष्णुपार्षदः सर्वे शृणन्तकुमुदादयः मूर्ति पत्ताञ्जलिपुडा आसीनं दीव्रतेजसमं तीव्रतेजसं कीडीर नरसादोलं नादिदूरचरा पृथक् ब्रह्मवाच तदा अस्त्यनन्ताय दुरन्तशक्तये विचित्रवीर्याय पवित्रकर्मणे यस्वस्य सर्गस्थिते संयमान् गुणैः स्वलीलया संददते अव्ययात्मने श्रीरुद्रोवाच कोपकालो युगान्तस्ते हदो अयम् असुरो अल्पक तत्सुतं वाक्योपश्रुतं वक्तं ते भक्तवत्सल प्रत्यनिधा परम इन्द्रवाच प्रत्यनिधः परमभवता प्रायदा न स्वभागः दैत्याक्रान्तं हृदयकमलं त्वत्कृहं प्रत्यबोधि कालप्रस्थं कियदितम् अहो नादः शुश्रूषतां ते मुक्तिस्तेषां न हि बहुमदा नारसिंह अभरिः किं ऋषिवचः त्वं नस्तव परममाप्तं यदात्मतेजो येन इदम् आदिपुरुषात्मकम् ससज्ज तत्प्रलुप्तः तत्प्रलुप्तम् अमुणात्यः शरण्यबाळ रक्षागृहीत वपुषा पुनरन्वंस्तः पितरऊचुः शातदानि न अधिभुभुजे प्रसवं धनुजैः तद्दानिः तीर्थ समये अभ्यभिपत्त तिलाम्बुः तस्य उदरान् नख विधिर्न बभात्य आचित् तस्मै नमो हरये अखिल धर्मगोप्त्रे चित्तावुचुः योनो गतिं योगसिद्धाम् असाधु आहाश्चित् योगतपोबलेन नानातत्त्वं तं नखे निर्ददार तस्मै दप्त्यं प्रणतः स्पो नृसिंह विद्याधरवुचुः नित्यप्रदक् धारणया अनुरातां न्यषेदत् अज्ञो पडवीर्यतृप्तः स येन संख्यः पशुपत्तहतस्तं मायां नृसिंह प्रणतास्म नित्यम् आकावुचुः येन पापेन दत्तानि स्त्रीरत्नानि हृदानि नः तत्पक्षपाडने नासां तत्तदानन्त नमोस्तुते ऊचो मणवो वयं तव निदेशकारिणो इति चेन देव परिबोधसेतवः भवतः कलश उपसंहृतः प्रभो करवामदे किम् अनुसादि किङ्करान् प्रजापति ऊचुः प्रजसा वयं ते परेशा आविसृष्टा न येन प्रजा वैः सृजामो निषिद्धः स एष त्वया भिन्नपक्षाणो छेदे जगन्मङ्गलं सत्त्वमुत्ते अवतारः अन्तरोचः वयं विभुः ते अडनाट्यकायः येनात्मसाप्तवेद्य बलौजसा कृतः स एष देहः भवता दशामिम किमत्पतस्थः कुशलाय कल्पते शरणौचुः हरिः तवाङ्घ्रिपङ्कजं बभाववर्गमाश्रितः यदेश साधुः हृच्छयस्त्वया सुरा समापितः यक्षावुचुः अयमनुचर्मुख्यः कर्मव्यस्तः मनोज्ञस्त विगतिति सुदेन प्राविदः वाहकत्वं तदुचरपरितापं तत्कृतं जानदाते हरहर उपनीत पञ्चविंशः किंपुरुषावुचुः भयं किंपुरुषास्त्वं तु महापुरुष ईश्वरः अयं कुपुरुषो नष्टो यकृतः साधुभिर्यदा वैतालिकावुचुः सभासु सत्रेषु दभामलं यशो यत्त्वः सपद्याम महतिं लवामहे यस्तम गणेशेत्ते प्रसवेश दुर्जनो तिष्ठ हतस्ते भगवन् यदामयः किन्नरवुचुः भयवेश किन्नर कणास्तवाणुगा गिरिजनः विष्टिममुना अनुगारित विष्टिम अमुना अणुकारिताः भवतः हरिस विजनो अवसादितोः नरसिंहनाद विभवाय नोभव कृष्णपार्षदवुचुः अत्येतत् हरिनररूपमद्भुतं
ते दृष्टं न सणतः सर्वलोकशर्म सो अयं ते त्रिकर एष विप्रसप्त तस्यदम यदनम् अनुग्रहाय विद्मः। इति श्रीमद्भागवते महापुराणे पारमहंस संहितायां अष्टमोऽध्यायः। ஸ்ரீ ஹரே நம ஸ்ரீ ஹரே நம ஸ்ரீ ஹரே நம கோபிகா ஜீவனஸ்மரணம் கோவிந்த கோவிந்தா. இப்போ பிரகலாதர் நரசிம்ம பகவான் பிரகலாதம் போனதுனால சாந்த நரசிம்மராக மாறி அபய ஹஸ்தத்தை தலையில் வச்சதுனால அவருக்கு பகவத் அனுகிரகத்தினால 43 ஸ்லோகங்கள் மழை திறந்த வெள்ளம் போல இப்போ வர்ஷிக்க போகிறார். பிரகலாத ஸ்துதி ரொம்ப விசேஷம், அதை நம்ம பார்க்கலாம் இப்போ இந்த அத்தியாயத்தில். ஸ்ரீ ஹரே நம ஸ்ரீ ஹரே நம ஸ்ரீ ஹரே நம கோபிகா ஜீவனஸ்மரணம் கோவிந்த கோவிந்த. अथ नवमोऽध्यायः। नारदवाच एवं सुरादय सर्वे ब्रह्मरुद्र पुरस्सरः नैवदम् असकन्मन्यो संरम्भं सुदुरासदं साक्षात् श्रीप्रेषितः देवे दृष्टः तन्महदद्भुतम् अतुष्ट असुतपूर्वत्वात् सा नोपेयाय संहिता प्रसादं प्रेषयामास। ब्रह्म अवस्थितम् अंदिके तदा प्रसमयो वेहि स्वपित्रे गुविदं प्रभुम् अतिथि छरगहे राजन् महाबाहुबुधाद्भुगः उपेत्य भुविकायेन ननम उत्तराञ्जलिः स्वपादमूले पतितं तमर्पगं विलोक्य देव कृपया परिप्लुतः उत्थाप्य तच्चिष्णि अददात् कराम्बुजं कालाहि वित्रस्त धियां हृदाभयं स तत्करस्पर्श हृदाखिल असुभः सपत्यभिव्यक्त परात्मदर्शनः तत्पादपद्मं हरि निर्वदौ तदौ दृश्यतनुः पिम्यहृत् असुलोचनः अस्तोषित् हरिमेघाग्र मनसा सुसमाहितः प्रेम कथया वाचा तन्यस्त हृदयक्षणः। प्रहलादवाच ब्रह्मादयत्सुरगणा मुनयो अदसित्ताः सत्वैकदानमदयो वचसां प्रवाहै नारादितुं पुरुगुणैर् अधुनापि पिप्रुः किं द्रष्टुमर्हति समे हरिरुप्रजादेः वन्द्ये धनापि जनरूपसुदौजस्ते च प्रभावबलपौरुषबुद्धियोगाः नाराधनाय हि भवन्ति परस्य पुंसो भक्त्या दुदोष भगवान् कचयोदपाय विप्रत्षत् गुणयुतात् अरविन्दनाभ पादारविन्द विमुखात् स्वपचं वरिष्ठं मन्ये तदत्विदमनो वचने हिदार्थ प्राणं पुनादि सकुलं नदुपूरिमाणः नैवात्मनप्रभृयं निजबलाभपूर्णो मानं जनात् अविदुषः करुणो वृणीदे यत्यज्जनो भगवते विदधीत बाणं तच्चात्मने प्रतिमुखस्य यदा मुखश्रीः तस्मादहं विगतविक्लव ईश्वरस्य सर्वात्मना महि गृणामि यदा मनीषं नीचो अजया गुणविसर्गम् अनुप्रविष्टः कोयेदयेन हि पुमान् अनुवर्णितेन सर्वे क्षमे विधिकरास्तव सत्वदाम्नो ब्रह्मादयो वयमिवेशन चोत्विजन्तः क्षेमाय बोधय उदात्मसुखाय चास्य विक्रीडितं भगवतो रुचिरावतारः तत्यच्च मन्यम् असुरश्च हतस्त्वयात्य मोदेद साधुरभिवृश्चिक सर्वहत्या लोकाच्च निवृत्तिं विदा तदयन्ति सर्वे रूपं नृसिंहं विभयाय जनाः स्मरन्ति नाहं दिव्यम् अजितते अधिभयानकास्य जिह्वात्कनेत्र प्रकटीर्तपसोक्रदंष्टात् आन्ध्रसजः शतजकेसर संगुकर्ण निःसादबीद दिगिवात् अरिभिन्नहाक्रात् तस्यास्म्यहं श्रवणवत्सलदुत्सहोक्त संसारचक्रकथनात् प्रसदं प्रणीतः पत्तस्वकर्मभिरुसत्तम दे अङ्घ्रिमूलं प्रीतो अपवर्गशरणं ह्वयसे गदानु यस्मात् प्रियवियोग सयोगजन्म सोहाक्षिणा सकलयोनिषु तह्यमानः दुःखौषधं तदभिदुःखमदत्प्रियाहं भूमन् भ्रमामि वदमे दव दास्ययोगं सोऽहं प्रियस्य सुहृदपरदेवदाय लीला कथास्तव नृसिंह विरिञ्चगीतः अञ्जस्थिर्दितर्ण्य अनुकृणन् गुणविप्रमुक्तो दुर्गाणि दे पदयुगालय हंससङ्गः बालस्त्यनेह शरणं पितरौ नृसिंह नात्वस्य चाहतुम् उदन्वदि मज्जदो नौहं तप्तस्य तत्प्रतिविदीर्य इहाञ्चस्यष्ट तावत् विबोधनुप्रदं तत् उपेक्षितानां यस्मिन् यदो यर्हि येनच्च यस्ति यस्मात् यस्मै यदा यदुति यस्तपरपरो भावः करोति विकरोति पृथक् स्वभावः संयोदितस्तत् अखिलं भवतः स्वरूपं माया मनः सृजति
कर्ममयं बलीयः कालेन चोदित गुण अनुमतेन पुंसः छन्दोमयं यत् अजय अर्पित षोडसारं संसार चक्रमज को अधितरेत् त्वदन्यः सत्वं हि नित्यं विजितात्मगुण गुणस्पदाम्ना कालो वशीकृत विसृज्य विसर्गशक्तिः चक्रे विशिष्टम् अजयस्वर षोडसारे निष्पिष्यमाणम् उपकर्ष विभो प्रपन्नं दृष्टा मया दिवि विभो अखिलदृष्ट्यमाणाम् आयुश्रियः विभव इच्छति याञ्चनो अयं यो अस्मत्पितुः कुपितहास विजृम्भितप्रू यस्फुर्जितेन लुलिता सदुदे निरस्तः तस्मात् अमुस धनुप्रदाम् अहमाशिषोज्ञ आयुश्रियं विभवम् ऐन्द्रियमा विरिञ्चात् नेच्छामिदे विलिलितान् उरुविक्रमेण कालात्मनोपणय मां निजकृत्य पुत्राशिषा श्रुतिसुखाः मृगदृष्टिरूपाः क्वेदं कलेबरमशेषजुर्जां विरोहः निर्व्यत्यते नतु जनो यदपीद यदभीति निर्व्यत्यते नतु जनो यदपीति विद्वान् कामानलं मदलभे समयन् दुराभिः पाहं रजप्रभ ईश तमो अधिके अस्मिन् जातः सुरेतरकुले क्व दवाणुकम्बा न ब्राह्मणो न तु सुभवस्क्य न वै रसाय न ब्राह्मणो न तु भवस्क्य न वै रमाय यन्मे अर्पितशरसि पद्मकरप्रसादः नैषा परावरं मदित् प्रबदो ननु स्यात् द्वन्द्वोर्यतः आत्मसुहृदो जगतस्तथाभिः संसेवया सुरधरोरिव दे प्रसादः सेवाणरूपमुदयो न परावरत्वम् एवं जनं निवेदितं प्रभवाहि कोपे कामाभिकाममनु यः प्रपदन् प्रसङ्गात् तत्त्वात्मसात् सरर्षिणा भगवान् गृहीतः सोऽहं कथं नु प्रसृजे दवभृत्यसेवां यत्प्राणरक्षणम् अनन्त पितृपतस्थ्यः मन्ये स्वभृत्य ऋषिवाक्यं मृदं विदातुं खड्गं प्रहृत्य यदवोचत् असत्विदित्सु स्वाम् ईश्वरो मदपरो अवधुकं तर्हरामि एकस्त्वमेव जगते तमुष्य यत् त्वम् आत्यन्तयो पृथक् अवस्यसि पृथगवस्यसि मत्यतश्च षष्ठः गुणव्यधिकरं निजमाय येदं नानेव दैर् अवसितं तत् अनुप्रविष्टः त्वं वा इदं सदसदेश भवां सतोऽन्यो माया यदात्म परबुद्धिरियं ह्यपार्ता यत्यस्य जन्मनिधनं स्थितिरीक्षणं च तत्त्वै तदेव वसुकालवतस्तिदर्भोः यस्येदमात्मनि जगत् विलयाम्बुमध्ये शेषे आत्मनः निजसुखानुभवो निरीह योगेन मिलितदृक् आत्मनिभीतं नित्रस्तुर्ये निस्थितो न दमो न गुणां च युङ्क्षे तस्य वेदे वपुरितम रजकालशक्त्यः संयोजित प्रकृतिधर्मण आत्मगूढम् अम्बस्क्यनन्तशयनात् विरमत् समाधिर्नाभिरभुत्स्वकणिकावड वन्महाब्जम् तत्सम्भवः कविरतो अन्यत् अवस्यमानस्त्वां बीजम् आत्महे ततम स्वबहिर्विचिन्त्य नाविन्दतत् शतमप्सु निमज्जमानः जाते अंकुरे कदमु कोपलवेद विबीजं स त्वात्मयोनिर् आदिविस्मित आस्थित अब्जं कालेन तीव्र तपसा परिशुद्धभावः त्वाम् आत्मनीशं भविगन्धमिवादि सूक्ष्मं बोधेन्द्रियाश्रयमये विदतं ततर्ष एवं सहस्रवदनाङ्घ्रि शिरकरोरु नासास्याघर्न नयन आवरणायुधाट्यं मायामयं सतुबलक्षित सन्निवेशं दृष्ट्वा महापुरुषमावमुदं विरिञ्चः तस्मै महान अयशिरस्तनुवं च पिप्रत् वेदद्रुहा अधिबलौ मधुकैटवाक्यौ अत्र अनयत् श्रुतिगणंस्तु रजस्तमश्च सत्त्वं तव प्रियतमां धर्मामणन्ति कीर्तं धृतिर्यगृषिदेव यशावतारे लोकान् विभावयसि हंसि जगत्प्रदीपान् धर्मं महापुरुषपासि युगानुवृत्तं चन्न कलुः यदवस्त्रियुगो अद सत्वं नैदन्मनस्तव कदासु विकुण्ठनाद सम्प्रीयते
दुरितदृष्टम् असाधुतीव्रं कामादुरं हर्षशोकभयैषणार्थं तस्मिन् कथं तव कतिम विमृशामि दीनः जिह्वैकदो अच्युतविकर्षति महावितृप्तो शिष्णो अन्यस्त्वबुधरं श्रवणं कुतश्चित् गानो अन्यतश्चपलतृक् पश कर्मशक्ति भक्त्या सपत्य इव गेहपदिं लुणन्ति एवं स्वकर्मपतितं भवति भव वैतरण्याम् अन्योन्य जन्म मरणासनं बीदबीदम् पश्यञ्जनं स्वपरविग्रह वैरमैत्रं हन्त्येति भारचर विबृहि मूढमत्य कोन्वत्रते अखिलगुरुः भगवन् प्रयास उत्तारणे अस्यः भवसम्भव लोभहेतुः मूढेषु वै महदो अनुग्रह आर्तवन्तो किं तेन ते प्रियजनान् अनुसेवतां नः तत्त्यजते परः दुरत्यय वैतरण्यास्तद्वेद्यकायन महामृदं भक्तचित्तः नैतद्विजय परदुरत्यय वैतरण्यास्तद्वीर्यगायनं महामृदं भक्तचित्तः सोचे ततः विमुखचेतस इन्द्रियार्थमाया सुखाय परमुत्पहदो विमूढान् कायेन देवमुनयः स्वविमुक्तिकामः मौनं चरन्ति वचनेन परात्तनिष्ठः नैतान् विहाय कृपणान् विमुमुक्ष एको नान्यं ततस्य शरणं प्रमुदो अनुपश्ये यन्मैदुनादिगृहमेदि सुखं हि तुच्छं कण्डूयनेन करयोरिव दुःखं प्रप्यन्ति नेह कृपणा बहुदुःखभाजः कण्डूदिवन्मनसिजं विषहेतधीरः मौनव्रतदभो अध्ययन स्वधर्म व्याख्यारहो जपसमाधय आपवर्ग्याः ताय परं पुरुषते त्वजितेन्द्रियाणां वार्ता भवन्त्युतं न वात्रतो ताम्बिकानां रूपे इमे सतसति तव वेदसृष्टेः बीजां गुराविव न चान्यत् अरूपकस्य व्यक्ता समक्षमुपयत्र विचिन्त्यते त्वां योगेन भक्तिमिव तादृशतान्यत स्यात् त्वं वायुरग्निर् अवनिर् प्राणेन्द्रियाणि हृदयं शतदानुग्रहश्च सर्वं त्वमेव सगुणो विघ्नश्च भूमन् नान्यत् वदन्त्यभिमनो वचसा निरुक्तं नैते गुणान्न गुणिनः महदातयो ये सर्वे मनप्रभृतयः सकदेवमत्यः आद्यन्तवन्तवर्गाय विदन्ति हि त्वाम् एवं विमृश्य सुधियो विरमन्ति शाब्दात् तद्दे अर्हत्तमनमस्तुति कर्मभोजाः कर्मस्मृतिचरणयोः हो श्रवणं कदायां संसेवया त्वयि विनेदि षडङ्गया किं भक्तिं जनः परमहंस कदौ लभेद अर्धवाच एतावत् वर्णितगुणो भक्त्या भक्तेन निर्गुणः प्रह्लादं प्रणतं प्रीतो यदमञ्जुरभाषत श्रीभगवानुवाच प्रह्लादपत्रपत्रं ते प्रीतोऽहं मे दे असुरोत्तम परं ऋणीष्व अभिमदं कामपूर अस्म्यहं नृणां माम् अप्रीणित आयुष्मन् दर्शनं दुर्लभं हि मे दृष्ट्वा मां न पुनर्जन्तुर् आत्मानं तप्तुमर्हति प्रीणन्ति ह्यत मां धीराः सर्वभावेन साधवः श्रेयस्काममहाभागाः सर्वासाम् आशिषं पदिम् एवं प्रलोप्यमानो अभि परिर्लोकप्रलोभनैः एकान्तित्वात् भगवति नैच्छत् तान् असुरोत्तमः श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे प्रह्लादचरिते भगवत्स्तवो नाम नवमोऽध्यायः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिकाजीवनस्मरणं गोविन्द गोविन्द अथ दशमोऽध्यायः अर्धवाच भक्तियोगस्य तत् सर्वम् अन्तरा यदार्भकः मन्यमानो ऋषिकेशं स्मयमाण उवाचः प्रह्लादोवाच मामं प्रलोभयोत्पत्त्या आसक्तं कामेषु तैर्परैः तत्सङ्गभेदो निर्भिन्नः मुमुक्षस्त्वाम् उपाश्रितः प्रत्यलक्षणं जिज्ञासु भक्तं कामेषु अचोदयत् भवान् अहं संसारबीजेषु हृदयग्रन्थिषु प्रभो अन्यदा दे अखिलगुरोः कडेद करुणात्मनः यस्ताशिष आशास्ते न स प्रत्य सवै वणिक् आशासाणो नवे प्रत्यः स्वामिन्याशिष आत्मनः स्वाम्यद स्वाम्यं यच्छन् योरादिचाशिषः अहं त्वकामस्त्वद्भक्तस्त्वं च स्वाम्यम् अणवाश्रयः नान्यदेह अवयोरर्थो राजसेवकयोरिव यदिराशीष मे कामान् वरांस्त्वं वरदर्शभ कामानां हृत्यसंरोहं भवतस्तु वृणे वरम्
इंद्रियाणि मन प्राण आत्मा धर्मो त्रिधिर्मतिः ह्री श्री तेज स्मृति सत्यम यस्य नश्यति जन्मनां विमुञ्चति यदा कामान् मानवो मनसि स्थितान् तस्यैव पुण्डरीकाक्ष भगवत्पाय कल्पते नमो भगवते तुभ्यं पुरुषाय महात्मने हरये अद्भुतसिंहाय ब्रह्मणे परमात्मने। नृसिंहोवाच नैकान्तनो मे मयि जात्विहाशिष आशा सदे अमुत्रचये भवत्विदाः अथापि मन्वन्तरम् एतदत्र दैत्यस्वराणम् अणुपुंस्वभोगान् कदा मदिज्ञाजुषमाण प्रियास्त्वम् आवेश्य मामात्मने सन्तमेघं सर्वेषु भूतेषु अधियज्ञमेषं यजस्व योगेन च कर्म हिन्वन् भोगेन पुण्यं कुशलेन पापं कलेबरं कालजवेन हित्वा कीर्तिं विशत्तां सुरलोकगीतां विदाय मावेश्यसि मुक्तवन्तः ते एतत् कीर्तयन् ह्यं त्वया गीतमिदं नरः त्वां च मां च स्मरन् काले कर्मबन्धात् प्रमुच्यते प्रहलादोवाच परं वरय एतत् ते परदेशान् महेश्वर यत्तनिन्दत्त पिता मेहे त्वाम् अवित्वांस्तेज ऐश्वरं वित्तामशास्यः साक्षात् सर्वलोकगुरुं प्रभुं तत्र हेदिः वृषादृष्टिस्तद्भक्ते मयि सा अभवान् तस्मात् पिता मे पूज्येत दुरं तत् दुस्तरात् अघात् ओदस्ते अभंग संदृष्टस्ततः कृपणवत्सल। श्री भगवानुवाच श्रीशब्दभिः पिता बोधः पितृभिः सकते अनघ यत्साधो अस्ति गृहे जादो भवान् वै कुलपावनः यत्र तच्च मद्भक्ता प्रशान्तः समदर्शिनः साधवः समुदाचारास्ते पूयन्त्यविकेकडाः सर्वात्मना न हिंसन्ति बोधक्रामेषु किञ्चन उच्चावचेष दैत्येन्द्र मद्भावेन गतस्पृहः भवन्ति पुरुषा लोके मद्भक्तास्त्वम् अणुव्रताः भवान् मे खलु भक्तानां सर्वेषां प्रतिरूपतृक् पुरत्वं प्रेतकार्याणि वेदबोधस्य सर्वशः मदङ्गस्पर्शनेनाङ्ग लोकान् यास्यति सुप्रजाः पृथ्वीं च स्थानमादिष्ट यथोक्तं ब्रह्मवादिभिः मय्यावेश्य मनस्ताद् कुरु कर्माणि मत्परः अद्वाच प्रह्लाद अभि तदा चक्रे पितुर्यत् साम्बरायिकं तदा आह भगवान् राजन् अभिषिक्तो त्रिजोत्तमैः प्रसाद सुमुखं दृष्ट्वा ब्रह्मणर्हरिं हरिं स्तुत्वा वाक्भिः पवित्राभिः ताः देवादिभिर्मृतः ब्रह्मवाच देवदेव अखिलाध्यक्ष बोधभावण पूर्वज दृष्ट्यादे निहत पापो लोकसन्तापनो असुरः यो असौ लप्तवरो मत्तो न वत्य मम सृष्टिभिः तपो योग बलोत्नत्तो समस्त निगमाणहन् दृष्ट्यास्य तनयः साधुन् महाभागवतार्पकः त्वया विमोचितो मृत्यु दृष्ट्या त्वं समिदो अधुना एतत्वपुस्ते भगवन् ध्यायतः प्रयतात्मनः सर्वतो गोप्तृ संद्रासन् मृत्योरपि जिकांसतः कुसुमोवाच एवं वरो असुराणां ते प्रदेय रत्नसम्भवः परक्रूर निसर्गाणाम् अहिनाम् अमृतं यदा नादवाच इत्युक्त्वा भगवन् राजंस तत्रैव अन्तर्तते हरिः अतृष्य सर्वबोधानां भोजित परमेष्ठिना ततः सम्भोज्य शरसा भवन्ते परमेष्ठिनं भवं प्रजापतिं देवान् प्रह्लादो भगवत्कलाः ततः काव्यादिभिः सात्तं मुनिभिः कमलासनः दैत्यानां दानवानां च प्रह्लादम् अहरोत् तदिनन्त्य ततो देवः प्रयुज्य परमाशिषः स्वधामानि ययु राजन् ब्रह्मात्यः प्रतिपूजितः एवं तौ पार्श्वतो विष्णुः पुत्रत्वं प्रापितौ तिथेः यदि स्थितेन हरिणा वैरभावेन तौ हदौ पुनश्च विप्रशापेन राक्षसौ तौ बभूवधुः कुम्भकर्णरसक्रीवौ हदौ तौ रामविक्रमैः शयाणौ यदि निर्भिन्न हृदयौ रामसायकैः तच्चित्तौ जहदोद्देहं यदा प्राक्तनजन्मनि दाविहाद पुनर्जातः शिशुबालक रोषजौ हरो वैराणपन्तेन पश्यतस्ते समीयदुः येन पूर्वकृतं यत्तत् राजान कृष्णवैरिणः जहस्त्वन्ते तदात्मनः कीटपेशस्कृतो यदा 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 भगवद् भक्तिः परमयाविदां लवाश्चैत्यादयमासां धात्म्यं हरेस्तच्चिन्तया ययुः आख्यातं सर्वमेतत्ते यन्मां त्वं परिपृष्टवान् तमघोषसुधादीनां हरेः सात्यमपि त्विषां एषा ब्रह्मण्यदेवस्य कृष्णस्य च महात्मनः अवतार कदा पुण्या वदो यत्रादिदैत्ययोः प्रह्लादस्य अनुचरितं महाभागवतस्य च
भक्तिज्ञानविरक्तश्च यादात्म्यं चास्य वै हरेः सर्गस्थित्य अप्यये सस्य गुणकर्माणवर्णनं परावरेशं स्थानानां कालेन व्यत्ययो महान् धर्मबाहवदानां च भगवान् येन गम्यते आख्याने अस्मिन् समं नादम् आध्यात्मिकम् अशेषतः एतत् पुण्यमाख्यानं विष्णोर्वीर्योपब्रह्मिदं कीर्तयत् सत्यया श्रुत्वः कर्मपाशे विमुच्यते एतत्य आदिपुरुषस्य ऋहेन्द्रलीलां तैत्येन्द्रयूधपवदं पडेद तैत्यात्मजस्य च सदां प्रचरस्य पुण्यं सत्त्वानुभावम् अहुदोभयं येदि लोकं योनं त्रिलोके पदभूरिभागा लोकं पुराणा मुनियो अभियन्ते तेषां गृहान् आवसदीति साक्षात् गूढं परं ब्रह्म मनुष्यलिङ्गं सवा अयं ब्रह्म महद्विमृत्य कैवल्यनिर्वाणसुगानुभूतिः प्रियसुहृदः व कलुः मादलेय आत्मार्पणीयो व्यतिकृत्य गुरुश्च न यस्य साक्षात् भववत्मजादिभिः ध्रुवं दियः वस्तुतयोपवर्णितं मौनेन भक्त्योपशमेन पूजितः प्रसीदतां येषस्य सात्वतां पदिः स एष भगवान् राजन् यदनोत् विहतं यशः पुरारप्तस्य देवस्य मयेन अनन्तमायिना राजवास कस्मिन् कर्मणि देवस्य मयो अहं जगदीशुदुः यदा चोपचिता कीर्तिः कृष्णेनानेन गत्यताम् आदवाच यज्जदा असुरा देव युज्यनेनोपबृंहितैः मायिनां परमाचार्यं मयं शरणमायुः स निर्मायः परस्त्यस्व औप्यायसीर्विभुः दुर्लक्ष्य अपायसंयोगः दुर्वितर्क्यं परिच्छदः तापिस्तेः असुरसेनान्यो लोकां स्त्रीणस्य स्वरान् ध्रुव स्मरन्तो नास्यान् चक्रुः पूर्ववैरम् अलक्षिताः ततस्ते शेस्वरा लोकः उवासात्येश्वरं विभो राहि नस्तावकान्तेव विनष्टं स्त्रीपुरालयैः अदा अनुगृह्य भगवान् मा वैष्टेरि सुरान् वधुः सरं धनुषि सन्तायः पुरे वस्त्रं यमुञ्चद ततः अग्निवर्णा यशव युद्वेदः सूर्यमण्डलात् ततः मयूग सन्दोह नादृश्यन्त पुरो यतः तैः स्पृष्टा व्यसवः सर्वे निवेदः स्म पुरोगसः दानानीय महायोगी मयः कूपरसे अक्षिपत् सित्तामृत रसस्पृष्टः वज्रसारा महोजसः उत्तस्तुर्मेघदलना वैद्युता इव भग्नयः विलक्ष्य भक्तसङ्कल्पं विमनस्कं वृषध्वजं तदायं भगवान् विष्णुस्तत्रोपायम् अकल्पयत् वत्स आसीत् तदा ब्रह्म स्वयं विष्णुरयं हि गौः प्रविश्य त्रिपुरं कालेः रसगोपामृतं पवौ दे असुराह्यपि पश्यन्तो न निषेधन् विमोहितः तत् विज्ञायः महायोगी असपालानिदं जगौ स्वयं विशवः स्वगात्तान् स्मरन्दैव गतिमच्यतां देव असुरो नरो अन्यो वा नेस्मरो अस्ति कश्चन आत्मनो अन्यस्य वा दिष्टं दैवेन अवोहितं त्वयोः अदासो शक्तिभिः स्वाभिः संभो प्रादनिकं यदात् धर्मज्ञानविरक्तिवृत्ति तव विद्या क्रियादिभिः तदं सूतं भजं वाहन् धनुर्वर्म सरादियत् सन्नप्तरतमास्ताय शरं धनुरुपाददे शरं धनुषि सन्धाय मुहूर्ते अभिजितेश्वरः अदाहतेन दुर्वेद्य हरो अदत्रिपुरो ध्रुव दिवि तुन्दुभयो नेदुर् विमानशतसङ्कुलाः देवर्षि पितृसिद्धेश जयेति कुसुमोत्करैः अवागिरन् जगुर्हृष्टः नन्द्रुतश्चाप्सरो गणाः एवं तक्त्वा पुरस्तिस्र भगवान् पुरः ध्रुवः ब्रह्मादिभिः स्तूयमानः स्मृतां प्रत्यपत्यते एवं विधान्यस्य हरेः स्वमायया विडम्बमाणस्य नृलोकमात्मनः वेद्यानि गीतानि ऋषिभिर्जगद्गुरो लोकान् पुणान् अन्यपरं वदामि किम् इति श्रीमद्भागवते महापुराणे परमहंस संहितायां सप्तमस्कन्धे युधिष्ठिरनारदसंवादे त्रिपुरविजयो नाम दशमोऽध्यायः। एवं विधान्यस्य हरेः स्वमायः विडम्बमाणस्य नृलोकमात्मनः वेद्यानि गीतानि ऋषिभिर्जगद्गुरो लोकान् पुणान्
अन्यवरं वदामि किम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे युधिष्ठिर नारद संवादे त्रिपुरविजयो नाम दशमोऽध्यायः श्रीहरे नमः श्रीहरे नमः श्रीहरे नमः गोपिका जीवनस्मरण गोविंदा गोविंदा ரொம்ப நாள் தச்சு விட்டு போச்சதால சரியாக படிக்க வரணும் தொடர்ந்து படிச்சுனே இருந்தால் பாராயணம் பண்ணிகிட்டே இருந்தால் அது வரும் ரொம்ப நாள் பொத்து படித்தா இப்படி தான் வரும் ஸ்ரீஹரி நம ஸ்ரீஹரி நம கோபிகா ஜீவனஸ்மரணம் கோவிந்தா கோவிந்தா இது 3வது நாள் கதை முடிகிறது இந்த 7வது ஸ்கந்தம் வந்து ஏற்கனவே படித்தோம் இருந்தாலும் அந்த பாகம் மறுபடியும் படிக்கணுன்ட்டு ஏன்னா சரியாக வரலன்றதால மறுபடியும் படித்தோம் சரி गोपिका जीवनस्मरण गोविंदा गोविंदा जय जानकीकांत स्मरणम जय जय राम राम हर हर नम पार्वती पति हर हर महादेव सिद्धि विनायक स्वामी की जय आंजनेय स्वामी की जय सद्गुरु महाराज की जय सकल साधुमंडली की जय श्री हरि नमः सीतापदे राम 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 श्री राम नाम संकीर्तन की जय श्रीमद् भागवत भगवान की जय राम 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 राम